सर्वेभ्यो नमस्काराः। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य पंचदश दिवसात्मक संस्कृत समारोहस्य अद्य पंचमः दिवसः वर्तते। अस्मिन् दिवसे भवतां सर्वेषां विदुषां विदुषीणां प्रतिभागिनां छात्राणां श्रोतॄणां च हार्दं स्वागतं व्याहरामः संस्थानपक्षतः। अधुना विदुषां व्याख्यानम् आयोज्यते। एतदर्थम् अस्याः सभायाः सञ्चालनाय संस्थानस्य सदस्याः सन्ति। आचार्य रूपेन्द्र तिवारी महाभागाः अत्र आगत्य आमुखपटलेऽस्मिन् सभां सञ्चालयति। आचार्याः रूपेन्द्र तिवारी महाभागाः इदानीं सभां सञ्चालयति। आचार्याः। धन्यवादाः। ध्वनिः आयाति? आयाति ध्वनिः आयाति। नमः सभाभ्यः सभापतिभ्यश्च। कदाचित् कालिन्दी तटविपिन संगीत करो, नमः सभाभ्यः सभापतिभ्यश्च। सभायां समुपस्थिताः विद्वद्वरेण्यः भवन्तः जानन्ति एव यद् अष्टसप्ततितमोत्तर द्विसहस्रवैक्रमाब्दे श्रावण मासे शुक्लपक्षे अद्य नागपंचम्यां तिथौ चतुर्वादने संस्कृत महोत्सवे भवन्तः समागतवन्तः सन्ति। अद्य अस्माकं सौभाग्यः यत् यस्य शास्त्रस्य या अथवा येन शास्त्रेण विना अस्माकं किमपि कार्यं न भवति। प्रत्येकस्मिन् क्षणे वयं यस्य शास्त्रस्य विषये एव चिन्तयामः। पाणिनीय शिक्षायामपि महर्षिभिः यस्य महत्त्वम् उक्तं ज्योतिषामयनं चक्षुः इति, तादृश शास्त्रस्य विद्वांसः तस्य शास्त्रस्य विषये कृत भूरि परिश्रमाः विद्यावारिधयः संपूर्णानंद संस्कृत विश्वविद्यालय वाराणसी तः समुपस्थिताः विद्यावारिधयः श्रीमन्तः मधुसूदन मिश्रवर्याः विराजमानाः सन्ति। मुख्य वक्तृत्वेन भवन्तः मुख्य वक्तृत्वम् अलंकुर्वन्तु इति प्रार्थये। इतोपि वास्तुशास्त्रे कृत भूरि परिश्रमाः इतोपि नैकेषु शास्त्रेषु अपि तथादृश कृत परिश्रमाः सन्ति। श्री लाल बहादुर शास्त्री संस्कृत विश्वविद्यालय नवदेहलीतः विद्यावारिधयः श्रीमन्तः अशोक थपलियाल महाभागाः इदानीं सभायां समुपस्थिताः सन्ति। तान् प्रार्थये भवन्तः
सभाध्यक्ष पदम अलंकुर्वन्तु इति। इतोपि मुख्यातिथि रूपेण विराजन्ते ज्योतिषशास्त्रे कृतभूरि परिश्रमः सहायकाचार्यः अध्यक्षाश्च सन्ति ये केंद्रीय संस्कृत विश्वविद्यालय एकलव्य परिसर अगरतला त्रिपुरातः विराजमानाः सन्ति। अस्मिन् महोत्सवे विद्यावारिधयः श्रीमन्तः ब्रह्मानंद मिश्रवर्याः भवतः मुख्यातिथि पदम अलंकुर्वन्तु इति प्रार्थये। ये अभ्यागताः सन्ति ते जानन्ति एव यद् ज्योतिषशास्त्रस्य महत्त्वं कियदस्ति तस्मिन् विषये। जन्मतः मृत्यु पर्यन्तं ये संस्काराः भवन्ति तस्मै इदं शास्त्रं कियद् महत्त्वपूर्णम् अस्ति तद्विषये भवन्तः जानन्ति एव। अतः केन विधिना अस्य महत्त्वम् अस्ति, कथं महत्त्वम् अस्ति, कियद् महत्त्वम् अस्ति, अस्मिन् विषये वयं शृणुमः। विषयः एव अस्ति वर्तमान ज्ञानस्य अतः वयम् अस्मिन् विषये शृणुमः। अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य ये पदाधिकारिणः सन्ति ते धन्यवादार्हाः सन्ति यद् एतादृशान् विदुषः अस्माकं कृते हस्तामलक इव कृतवन्तः। अतः तेषां कृते भूयो भूयः धन्यवादान् व्याहरामि। अस्तु इदानीं सभाध्यक्षान् अहं प्रार्थये सभां संचालनाय। आज्ञां ददतु भवन्तः। ध्वनिः आयाति? मनीष महोदय? आम् आम्, ध्वनिः आयाति। इदानीम् आचार्याः इदानीं सभाध्यक्षाः न राजन्ते खलु? अथवा अंतर्जाल समस्या अस्ति चेत् अत्रैव वक्तव्यम्। सन्ति। अहम् अस्मि अत्रैव। आमाम्, आज्ञां ददतु भवन्तः। अग्रे सारयन्तु इति वस्तु। आमामाम्, धन्यवादाः। इदानीं मंगलाचरणाय सर्वप्रथमम् अहम् आवाहयामि कटनी मध्य प्रदेशतः वेदभूषणः आशीष शुक्लः। एनम् आवाहयामि। भवान् आमुखपटले समागत्य मंगलम् आचरन्तु इति। सर्वेभ्यो नमो नमः। मम ध्वनि आयाति? आमाम्, आगच्छति। वदन्तु भवन्तः। श्री गणेशाय नमः। श्री सरस्वत्यै नमः। श्री वेदपुरुषाय नमः। श्री गुरुचरणकमलेभ्यो नमः। ओम
गणनाथ सरस्वती रविशुक्र बृहस्पति पंचैतान् संस्मरे नित्यम् वेदवाणीं प्रवर्तयेत् अजास्यतीतवर्णः स्यात् यजुर्वेदोक्षसूत्रधृक् वामे कुलिशपाणिस्तु भूतिदो मङ्गलप्रदः हरिः ॐ कस्तवाजो नक्ति सतवाजो नक्ति कसमै तवाजो नक्ति तस्मै तवाजो नक्ति कर्मणे वाम्पेखाय वाम प्रतियुष्टगुं रक्षाः प्रतियुष्टा अरातयो निष्टप्तगुं रक्षो निष्टप्ता अरातयाः उर्पन्तरिक्षमन्वेति धूरसि धूर्पधूर्पन्तन् धूर्पतञ्जोऽस्मान् धूर्पतितन् धूर्पचम्पयन् धूर्पामः देवानामसि बह्नितामक्कुं सस्नेतामं पपरीतामन् जुष्टतामन् देवाहूतामम् अर्होतामासिहा विर्था नन्दरिक्कुं हसवामापार्माति जज्ञापतिर्पारेखीता विष्णुस्तवाक्रमतामुरुपाताय पाहतगुं रक्षो गच्छन्तां पञ्च देवस्य यतवा सवितुः परसवे स्वेनो बाहुभ्यां पूषणो हस्ताभ्याम् अग्नये जुष्टं गृह्णाम्यग्नि होमाभ्यां जुष्टं गृह्णामि भूतायतवा नारातये स्वरभिविक्ष्ये खन्दरिक्कुं हन्तान् दुर्चाः पृथिव्यामुत्पन्तारिक्षमन्वे मे पृथिव्यास्त्वाना भूतायतवा नारातये स्वरभिविक्ष्ये खन्दरिक्कुं हन्तान् दुर्चाः पृथिव्यामुत्पन्तारिक्षमन्वे मे पृथिव्यास्त्वाना भौसातयाम्यद्वितीया उपस्थेऽग्ने हवियत्कुं रक्षा हरिः ॐ भूर्भुवः स्वः सर्वेभ्यो नमो नमः धन्यवादः प्रणाम धन्यवाद। स्वागतं कर्तुं सर्वेषाम्। अहं पुणे महाराष्ट्रतः अभिनव जोशीम् आचार्यम् आवाहयामि। भवान् समागत्य स्वागत गीतम् आरभताम् इति। सर्वेभ्यो अभिनव नमो नमः। जोशी। सर्वेभ्यो नमो नमः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरोर्गिर्बाणभाषाया त्वदीयं स्वागतं कुर्मः। गुरोर्गिर्बाणभाषाया त्वदीयं स्वागतं कुर्मः। दिनन्नो धन्यतममेतत् इयं मङ्गलमयी वेला। दिनन्नो धन्यतममेतत्
इयं मङ्गलमयी वेला वयं यत् बालकायेते त्वदीयं स्वागतं कुर्मः वयं यत् बालकायेते त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः न काचित् भावना भक्तिः न काचित् साधना शक्तिः न काचित् भावना भक्तिः न काचित् साधना शक्तिः परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः परं श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदन मेतदेवैकं किमधिकं ब्रूमहे श्रीमन् निवेदन मेतदेवैकं न बाला विस्मृतिन्नेया त्वदीयं स्वागतं कुर्मः न बाला विस्मृतिन्नेया त्वदीयं स्वागतं कुर्मः महामहनीयमेधाविन् त्वदीयं स्वागतं कुर्मः गुरो गिर्वाणभाषाया त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः त्वदीयं स्वागतं कुर्मः सर्वेभ्यो नमो नमः। सुमधुरं गीतं गीतवन्तः भवन्तः अभिनव जोशी महोदयः धन्यवादाः। अलं विस्तरेण यतोहि वयं शृणुमः महत्वपूर्णं विषयं भवन्तः जानन्ति एव यत् वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता अर्थात वर्तमान शताब्दी यदस्ति एकविंशति शताब्दी अस्यां शताब्द्यां ज्योतिर्विज्ञानस्य महत्वं किं महत्वम् अस्ति अथवा महत्वं नास्ति यदि महत्वम् अस्ति चेत् यदस्ति अस्य उपयोगिता कियदस्ति इत्यस्मिन् विषये विस्तरेण विस्तारयिष्यन्ति अस्माकं ज्योतिर्मर्मज्ञाः परम श्रद्धेयाः संपूर्णानंद संस्कृत विश्वविद्यालय विद्यायाः नगर्याः समागतवन्तः श्रीमन्तः विद्यावारिधयः मधुसूदन मिश्रवर्याः सन्ति। प्रार्थये भवन्तः आमुखपटल माध्यमेन समागत्य अस्मिन् विषये अवबोधयन्तु इति।
आदित्यादि नवग्रहाः शुभकराः मेषादयो राशयो नक्षत्राणि संयोगकाश्च तिथयः तद्देवतास्तदगणाः मासाख्याः ऋतवस्तथैव दिवसाः सन्ध्यास्तथा रात्रयः सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् सर्वे स्थावरजङ्गमाः प्रतिदिनं कुर्वन्तु नो मङ्गलम् सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् श्रोतुं शक्यते वा? आम् महोदय अच्छा, धन्यवादः। शक्यन्ते। आमां वदन्तु गच्छन्तु भवन्तः। इदानीं प्रस्तुते व्याख्यानक्रमे छत्तीसगढ़ संस्कृत शिक्षा संस्थान द्वारा समायोजितायां अस्यां व्याख्यानमालायां अस्याः श्रृंखलायाः अद्यतने प्रकल्पे इदानीं सभाध्यक्षपदम् अलङ्कुर्वाणाः अस्माकं गुरुकल्पाः अग्रजाः आचार्याः नवदेहलीस्थ केंद्रीय संस्कृत विश्वविद्यालयस्थ आचार्याः थपलियाल महोदयाः मुख्यातिथिरूपेण विराजमानाः अगरतलातः आचार्याः ब्रह्मानंद मिश्र महोदयाः तथा च संस्थानस्य वरिष्ठाः अधिकारिणः सुन्दरस्यास्य प्रकल्पस्य आयोजकाः कार्यक्रमस्य संयोजकाः संचालकाः आचार्याः रूपेन्द्र तिवारी महोदयाः अन्ये सर्वेपि ज्योतिषशास्त्र जिज्ञासवः श्रोतारः मत्कृते तावत् अवसरं दत्तवद्भ्यः सर्वेभ्यः धन्यवादान् वितीर्य किंचित् प्रकरणम् अनुसृत्य विनिवेदयामि। वस्तुतः ज्ञान परंपरायां भारतीय ज्ञान परंपरायां वैदिक वाङ्मये ज्ञानस्य ये स्तंभाः निर्धारिताः तेषु स्तंभेषु विशिष्टः कश्चन स्तंभविशेषः शास्त्रस्यास्य वर्तते। प्रयतेऽहं यत् सरलया गिरा एव किंचित् विवृणोमि तावत् यथा सौकर्यं श्रोतॄणां कृते मेलनं विधाय किंचित् निवेदयामि। वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता इति विषयम् अधिकृत्य किंचित् निवेदयिष्यामि। वस्तुतः जगति तले ज्ञान परंपरायां द्वे एव विज्ञाने आस्ताम् इति ऐतिहासिकानां मतम्। एकं तावत् आयुर्विज्ञानम्, एकं तावत् ज्योतिर्विज्ञानम्। ऐतिहासिक दृष्टि से हम समीक्षा करें तो कथनचित आयुर्विज्ञान एवं ज्योतिर्विज्ञान यही दो विज्ञान समानांतर रूप से ऐतिहासिक ज्ञान परंपरा में चले आ रहे हैं। इदानीं तावत् अविरल क्रमेण अन्ये सर्वेपि पक्षाः कालांतरेण प्रवृत्ताः। ज्योतिर्विज्ञानस्य स्वरूपं कालांतरे परिवर्धितं परंतु मौलिकतया सृष्टितः समारभ्य एव ज्योतिर्विज्ञानस्य उत्पत्तिः वर्तते इत्यत्र न कश्चन संदेहावसरः न कश्चन विरोधावसरः। यतोहि अस्यां प्रकृतौ एव ज्योतिर्विज्ञानस्य बीजानि वर्तन्ते।
भवतु ज्योतिर्विज्ञानस्य प्रासंगिकता का इति विचारणे सर्वादौ मनसि जिज्ञासा इयं समुदेति। बहवः शब्दाः श्रूयन्ते, ज्योतिषशास्त्रं, खगोलशास्त्रं, ज्योतिर्विज्ञानम्। आधुनिक समवायेपि केचन शब्दाः पर्यायवाचिनः शब्दाः समागताः। अतः पारिभाषिकतया अस्माकं शास्त्रेषु सामान्यतया निरूपितं ग्रहनक्षत्राणां गतिम् अधिकृत्य कृतं शास्त्रं ज्योतिषशास्त्रमिति काचित् निरुक्तिः वर्तते। अर्थात खगोलीय वस्तुतः ग्रहनक्षत्राणाम् इति औपलक्षणिकं खगोलीय पिंडानां गतिं स्थितिं च अधिकृत्य कृतं शास्त्रं ज्योतिषमिति किंचित् तावत् सामान्य पारिभाषिकं स्वरूपम् अस्य अस्माकं कृते प्राप्यते। सामान्यतया खगोलीय पिंडों के अध्ययन की विधा, जिस विधा के द्वारा इसका अध्ययन किया जाए उसे ज्योतिष शास्त्र कहा गया। यह एक पारिभाषिक उपलक्षण दिया जाता रहा है। कालांतरे अस्य वैशिष्ट्यं किमपि अस्य सौष्ठवं निधातुम् आचार्यैः स्वीयासु रचनासु व्युत्पत्तिः प्रदत्ता। यथा भास्कराचार्येण द्योतन्ते प्रकाशन्ते ग्रहनक्षत्राणि तथा द्युतदीप्तौ इत्यस्मात् धातोः द्युतेरिषन्नादेश्च जः तथा च अर्षादिभ्यो अच् इति व्याकरण निष्पत्त्या उणादित्वात् अयं शब्दः ज्योतिष शब्दः प्रकाश पर्यायः निष्पादितः। भवतु भास्कराचार्य ने इसकी व्याख्या करते हुए एक विस्तार दिया कि जो भी प्रकाशमान पिंड हमें इस जगत में दिखाई देता है वह सब ज्योतिष शास्त्र के अंतर्गत है, वह सब ज्योतिर्विज्ञान की श्रेणी में है। ऐसा भास्कराचार्य ने सिद्धांत शिरोमणि की अपने वासना भाष्य में उन्होंने इसका निरूपण किया। तो एक नई परिभाषा आ गई। प्राचीन काल में ग्रह नक्षत्रों तक ही सीमित थी, या परिभाषायाः संकोचः आसीत् ग्रह नक्षत्राणां सापेक्षं, तस्य विस्तारः आचार्य भास्करेण प्रतिपादितः। अत्र इदं अवधेयं यत् ग्रह नक्षत्राणाम् अवलोकने अस्माकं जिज्ञासा, अस्माकं उत्कंठा एव कारणभूता। प्राचीन समये ये अस्माकं ऋषयः महर्षयः स्युः तेषां कृते किंचिदपि अज्ञेयं नासीत्, तथापि खगोलीयानि पिंडानि महदाश्चर्यजनकानि प्रकृत्या अस्माभिः तस्य प्रभावः दृश्यते इति धिया कश्चन जगतः खगोलपिंडस्य च उभयोः कश्चन सम्बन्धविशेषः वर्तते इति मनसि निधाय कश्चन समवेतम् अध्ययनं प्रारब्धमिति। खगोलीय पिंडों के प्राचीन आचार्यों ने देखा कि कुछ पिंडों के, कुछ वनस्पतियों के चंद्रमा की किरणों से संपृक्त होने पर वनस्पतियों में चेतनता आ जाती है, सूर्य की संपृक्तता से उनमें चेतनता आ जाती है। तो जब इन वनस्पतियों का प्राकृतिक शक्तियों से समागम होता है तो उनमें किसी विशेष प्रकार की ऊर्जा का संचार देखा जाता है। यह जो प्राकृतिक विक्षोभ ग्रहों के किरणों का, ग्रहों के प्रभाव का इस भूमंडल पर देखा गया, उससे मानव मेधा को यह जिज्ञासा हुई कि अन्य भी कारण हो सकते हैं, अन्य भी प्रभाव इसके हो सकते हैं। इस पांच भौतिक मनुष्य की इस संरचना पर भी खगोलीय पिंडों के परस्पर चार का, गति का एक प्रभाव उत्पन्न हो सकता है। इसी कारण मूलतः ज्योतिर्विज्ञान के अध्ययन की कई शाखाएं विकसित हुई। वस्तुतः एकमेव ज्योतिर्विज्ञानम गणित रूपम मौलिकम आसीत्, परंतु सर्वेषां कृते अध्ययन सौविध्याय किंच तस्य ज्योतिर्विज्ञानस्य प्रतिपदं प्रभावम् अंगीकरणाय शास्त्रस्यास्य कालांतरे स्कंध विभाजनं जातम्। आदौ एकमेव आसीत्, मौलिकम् आसीत्, तत्र केवलं काल निर्धारणमेव अस्य मुख्यं प्रयोजनम्। वैदिक काल में ज्योतिष शास्त्र का मुख्य प्रयोजन केवल काल निर्धारण था।
तो उस समय उसकी प्रासंगिकता भी केवल काल की ही थी, क्योंकि वैदिक सभी अनुष्ठानों के शुभाशुभत्व, सफलत्व या असफलत्व का विधान शुभ मुहूर्त में किए जाने पर ही निर्धारित था। इसलिए वेदांग ज्योतिष में आचार्य लगत कहते हैं, तस्मादिदम काल विधान शास्त्रम यो ज्योतिषम वेद से वेद यज्ञान। कालांतर में यह काल शास्त्र, काल विधायकम ज्योतिष शास्त्रम कालांतरे परिवर्त्य किंचित तावत विशिष्टम रूपम अवाप्तवान। तब उस ज्योतिष शास्त्र के तीनों स्कंधों में, त्रिषु स्कंधेषु किंचित वैशिष्ट्यम आदाय तस्य स्कंधत्वम आचार्य ही विभक्तम। पुनः मौलिकः स्कंधः गणित एव, परंतु शुभाशुभ फल निर्धारणाय आधारद्वयं व्यक्तीकृतम्। प्रथमस्तावत् वैयक्तिकः निर्णयः, कस्यचित् जातकस्य जन्म कालं गृहीत्वा तत्र शुभाशुभ ग्रहणानाम् अनुरोधेन तस्य शुभाशुभत्वं निरूपणीयम् इति कश्चन एकः पक्षः, जिसमें हम एक जातक विशेष के कालखंड को लेकर के ग्रह गति, स्थिति और युति के आधार पर उसके जातक में बनने वाले विशेष योगों का निरूपण करते हैं। यह एक विशेष प्रकार की शाखा प्रस्फुटित हुई, जिसको हमारे यहाँ जातक स्कंध कहा जाता है, जिसको हमारे यहाँ होरा स्कंध कहा जाता है, जिसके विषय में बड़ा प्रसिद्ध है, यदुपचित मन्य जन्मनि शुभाशुभम तस्य कर्मणः पंक्तिम व्यंजयति शास्त्रमेतत् तमसि द्रव्याणि दीपैव। व्यक्ति के कर्म विपाक से उपार्जित शुभाशुभ फलों के निर्णय को कहने के लिए इस स्कंध का प्रणयन हुआ। जब व्यक्तिगत शुभाशुभ निर्णय होने लगे और व्यक्तिगत शुभाशुभ निर्णय एक साथ एक सापेक्ष होने पर भी भिन्न भिन्न जातकों के पृथक पृथक निर्णय देखे जाने लगे, तब एक विशेष विचिकित्सा हुई कि निश्चित रूप से सामूहिक जनसम्मर्द पर किसी व्यक्तिगत जातक का जिस प्रकार से हम फलादेश करते हैं, येन प्रकारेण कस्यचित् जातक विशेषस्य शुभाशुभत्वम् अस्माभिः निर्णीयते, तथैव कस्यचित् राष्ट्र विशेषस्य, कस्यचित् स्थल विशेषस्य, कस्यचित् देश विशेषस्यापि निर्णयः अस्माभिः कर्तुं शक्येत इति धिया संहिता स्कन्धस्य निरूपणं जातम्। अतः ज्योतिष शास्त्रस्य विकास परंपरायां न केवलं वर्तमान शताब्द्याम् अपितु यथा सौकर्यं यस्मिन् समये यथानुगुणं यथानुपेक्षितं परिवर्धनं संशोधनं विभाजनं शास्त्रेऽस्मिन् अभवत् इत्यत्र न कश्चन संदेहावसरः। तावत् ज्योतिष शास्त्रस्य इयं या इतिहास परंपरा, इयं या गौरवशालिनी विकास परंपरा, सा परंपरा नूनं समय सापेक्षा वर्तते। परंतु ज्योतिष शास्त्रस्य एते ये त्रयः स्कन्धाः, तेषां स्कन्धानां अध्ययनम्, अध्यापनं, परिवर्धनं यथा समयं चलति एव, परंतु समस्या कुत्र उत्पद्यते? वर्तमान समये एतेषां त्रयाणाम् अस्माकं ऋषीणां परिकल्पनायाम् उद्देश्यं किमपि विशिष्टम् आसीत्, परंतु वर्तमान समये एतेषां त्रयाणां स्कन्धानां पार्थक्यम् अस्माभिः कारितम्। पार्थक्यम् इत्युक्ते तेषां स्कन्धानां परस्परम् एकत्वं कदाचित् आसीत्, परंतु इदानीं ज्योतिष शास्त्रस्य एकः पक्षः पृथक्तया कार्यं करोति, एकः पक्षः पृथक्तया कार्यं करोति। अनेन प्रायशः किं भवति, अस्माकं ये वैज्ञानिक पक्षाः सन्ति, गणितेन सम्पृक्ताः ये पक्षाः सन्ति, येषां तथ्यानां निरूपणम् अस्माभिः क्रियते, तेषां सर्वेषां तथ्यानां कश्चन वैज्ञानिकः आधारः अस्माकं गणिते वर्तते। तस्य आधारस्य निरूपणं विश्वपटले अस्माभिः कर्तुम् इदानीं तावत् न शक्यते, यतोहि त्रयाणां किंचित तावत् त्रिषु स्कन्धेषु किंचित पार्थक्यम् अस्माभिः कारितम्। अतः वर्तमान शताब्द्यां ज्योतिष शास्त्रस्य प्रासंगिकता
इति विषयम् अधिकृत्य यदि विचारयामः तर्हि प्रथमस्तावत् अस्माकं कृते इदं विचारणीयं यत् ज्योतिषशास्त्रस्य कस्मिन् कस्मिन् पक्षे अवदानं भवितुमर्हति। पश्यामो वयं गणितक्षेत्रे यतोहि अस्मिन् जगति द्वयोः वस्तुनोः परस्पर कश्चन सम्बन्धः। ज्योतिर्विज्ञानस्य विषयः कः? द्वयोः वस्तुनोः तस्य परस्पर सम्बन्धस्य ज्ञानमेव मुख्यं लक्ष्यम्। जडयोः भवतु, जड जीवयोः भवतु, जीवयोः भवतु, द्वयोः पदार्थयोः परस्पर सम्बन्ध ज्ञानमेव मुख्यतया ज्योतिषशास्त्रस्य ज्ञानं। तत्र आधारभूतः ग्रहाचारो भवेत्, आधारभूतः अस्माकं कृते द्वादश भावाः आधारभूताः स्युः, परन्तु मुख्यं किमस्ति? जड़ जीवयोः अथवा जीव जीवयोः अथवा जड़योः द्वयोः परस्पर सम्बन्ध ज्ञानमेव ज्योतिषशास्त्रस्य मौलिकं तावत् बीजं वर्तते। तत्र दर्शनं भवतु अन्यत् किमपि भवतु वा, तत्र गणितमेव सर्वेषां मूलमिति जानीमो वयम्। अतः गणितस्य ये सिद्धान्ताः भारते प्रसृताः इदानीमपि वैदिक गणितम् आश्रित्य भारत सर्वकारेण अन्येषु राज्येषु बहुषु राज्येषु प्रायशः अहं चिन्तयामि राजस्थान सर्वकारेण मध्यप्रदेश सर्वकारेण स्वकीये पाठ्यक्रमे गणितस्य वैदिक गणितस्य केचन तथा भूताः पक्षाः न्यस्ताः येषां साक्षात्तया विन्यासः अस्माकं ज्योतिषशास्त्रस्य ग्रन्थेषु तावत् लीलावत्यां बीजगणिते अस्माभिः अवलोक्यते। वैदिक गणितस्य अध्ययनं यदि अपेक्षितं वर्तते, प्रायशः अद्यतनीयाः छात्राः आदौ यदि कश्चन विषयः तथा भूतः वर्तते यस्मात् विषयात् भयं वर्तते तेषां मनसि, स विषयः तावत् गणितविशेषः एव। परन्तु वैदिक गणितरीत्या कथं बालानां सुखबोधाय गणितस्य अध्यापनं कार्यम् इत्यस्य तावत् अप्रतिमम् उदाहरणम् अस्माकं सविधे भास्कराचार्य विरचिता लीलावती वर्तते, बीजगणितं वर्तते। वयं पाठयामः, प्रायशः समस्या का समागच्छति, अस्माकं ये छात्राः इदानीं प्रायशः अभिभावकाः चिन्तयन्ति आदौ कश्चन छात्रः दशमी कक्षा पर्यन्तं तावत् आधुनिकं तावत् किमपि पठेत्, कालान्तरे यदि संस्कृतम् इच्छति चेत्, जिज्ञासा वर्तते चेत्, तर्हि कालान्तरे उत्तर मध्यमायां प्राक्शास्त्रिकक्षायां वा प्रविष्टो स्यात्। तदानीं किं भवति, अस्माकं पाठ्यक्रमे तु एकादश कक्षायाम् अथवा प्राक्शास्त्रिकक्षायां तस्याः लीलावत्याः बीजगणितस्य वा विन्यासः नास्ति। प्रायशः ते चिन्तयन्ति यत् दशमकक्षापर्यन्तम् एतेषां विषयाणाम् अवगाहनम् अस्माभिः कृतमिति। परन्तु या शैली आचार्याणां वर्तते, गणिताध्ययनस्य कीदृशी शैली भवेत्, कथं तावत् सुरुचिकरेण माध्यमेन सर्वतया तस्य अध्यापनं स्यात् इत्यस्य ज्ञानं कथञ्चित् अस्माकम् इदानीं तावत् अस्मत्सुपि नास्ति। किमर्थं? वयमपि तस्यामेव श्रृङ्खलायां स्मः। इदानीं षष्ठकक्षातः न्यूनातिन्यूनं प्रथमातः आधारीकृत्य गणितस्य अध्यापनं यदि स्यात् तर्हि नूनं पुरा किमासीत्, भवन्तः किमपि अध्ययनं कुर्वन्तु, परन्तु व्याकरणे लघुसिद्धान्तकौमुद्याः अध्ययनं, ज्योतिषे लीलावत्याः अध्ययनं, केचन तथा भूताः स्थापिताः मानकग्रन्थाः आसन्, येषां ग्रन्थानां अध्ययनेन सामान्यतया सामान्यजनस्य बौद्धिकः तावत् कश्चन विकासः भवेत् इति अस्माकं धारणा आसीत्। अत एव इदानीं पुनः सर्वकारः चिन्तयति भारतीय ज्योतिर्विज्ञानेन साकं गणितस्य कश्चन सम्बन्धः स्यात्, तं सम्बन्धम् आधारीकृत्य पारंपरिकाः अस्माकं ये ज्योतिर्विदः वर्तन्ते तेषां समावेशः भवेत्। तेन अस्माकं ये छात्राः वैदिक गणित पक्षतः उन्मुखीकृताः वर्तन्ते तेषां पुनः अस्मिन् विषये प्रवेशः स्यात् इत्यस्मिन् विषये IIT रुर्की मध्ये आचार्याः नरेन्द्र पुरी महोदयाः वर्तन्ते, IIT खड़गपुर मध्ये अपि केचन सन्ति। एतेषां विषये अस्माकं प्रासंगिकता अस्माभिस्तु नानुभूयते, परन्तु आधुनिकैः गणितविद्भिः अस्मिन् प्रकल्पे महान् प्रयासः, स्तुत्यः प्रयासः विहितः इति
सफलाः परिणामाः अपि अस्माभिः अवलोक्यन्ते। पुनः अग्रिमे प्रकल्पे पश्यामः बहवः सन्ति पक्षाः। ज्योतिर्विज्ञानस्य अवदानमपि अस्ति, शून्यस्य आविष्कारोऽपि अस्ति, पाइथागोरस् प्रमेयस्य आविष्कारोऽपि अस्ति, परन्तु एतत् सर्वं तावत् ऐतिह्यं वर्तते। ऐतिह्यम् अवलोक्य किमपि अस्माभिः तावत् तस्य गाथा तु भवति एव, परन्तु वर्तमान परिदृश्ये अस्माभिः केन्द्रीय शिक्षा मंडलेषु अपि अध्ययन पाठ्यक्रमेषु अपि सर्वत्र प्रायशः इदानीं नवीन शिक्षा नीतौ अपि कथंचित् संस्कृत गणित विषयाणां समावेशः आधुनिके क्रमे भवेत् इति प्रस्तावः सर्वकारपक्षतः दीयते, परन्तु अस्माभिः ज्योतिर्विद्भिः अथवा संस्कृतानुरागिभिः तथा भूतः प्रयासः न विहितः। इदानीम् अस्माकं कृते कश्चन अवसरः वर्तते, यतोहि इदानीं संक्रमणकालः वर्तते। अस्माकं नूतन शिक्षा नीतिमधिकृत्य पाठ्यग्रन्थाः निर्मिताः निर्माणप्रायाः सन्ति। अतः इदानीम् अस्माकं कृते अयं स्वर्णिमः अवसरः यत् एतेषां विषयाणां वारमेकं यदि केवलम् आस्वादनं भवति सर्वेषां कृते, पुनः स्वयमेव ते समागत्य अस्मिन् विषये प्रवृत्ताः भविष्यन्ति। अस्माकं केवलम् इदमेव दायित्वं, केवलम् उन्मोचनं नेत्रोन्मीलनम् अस्माभिः कर्तव्यम्। अतः अस्मिन् विषये ज्योतिर्विज्ञानस्य प्रासंगिकता गणिताध्ययन विषये, भारतीय गणितस्य अध्ययन विषये, विज्ञान विषये महान् महत्त्वं वर्तते। पुनः पश्यामो वयं ज्योतिषशास्त्रस्य गणितीय पक्षम् अधिकृत्य आदौ किञ्चित् ब्रूमः, तदनन्तरम् एकैकं पक्षम् अधिकृत्य चर्चयिष्यामः। अपरं वर्तते तावत् चिकित्सा क्षेत्रे। चिकित्सा क्षेत्रेपि अस्माकं कृते महती समस्या। भवतु नाम विज्ञानस्य बहवः पक्षाः समागताः। इदानीं शताब्द्यामस्यां प्रायशः चिकित्सानां सर्वासां विधीनां सर्वासां गतीनाम् अस्माभिः विनियोगः कर्तुं शक्यते, परन्तु प्राकृतिक विक्षोभः, तस्य पूर्वानुमानं, प्राकृतिक चेतसः गतिस्थिति ज्ञानम् इदानीमपि कर्तुम् अस्माभिः न शक्यते। सांघितिक दृष्ट्या वार्षिकस्य कस्यचित् स्थल विशेषस्य शुभाशुभत्वम् अस्माभिः निरूप्यते, परन्तु अवलोकयन्तु इदानीम् एकोऽपि विषाणुः, तस्य विषाणोः अपि किमपि तावत् तस्य प्राक् स्वरूपं पश्चात् स्वरूपं, तस्य लीनत्वं, तस्य उदयत्वं वा अस्माभिः वैज्ञानिक दृष्ट्या किमपि ज्ञातुं न शक्यते। भवतु प्रश्नोऽपि समुदेति, ज्योतिर्विद्भिः कथं न संकेतितं, ज्योतिषशास्त्रे कथं न तावत् संकेतः न कृतः इति। वस्तुतः अस्माकं कृते संहितायां यावत् पर्यन्तं कश्चन प्रश्नः न भवति तावत् पर्यन्तम् अपृष्टे प्रश्ने तस्य समाधानं, तस्य वा उत्तरं किमपि अस्माभिः दातव्यम्, अयं नियमः नास्ति इति। अतः संहिता ग्रन्थेषु प्रतिसंवत्सरं तावत् शुभाशुभं फलं निरूपितं वर्तते। अतः अस्मिन् विषयेपि समवेत अध्ययनस्य नितान्तम् आवश्यकं तावत् कारणं वर्तते। पश्यामो कस्यचित् जातकस्य अथवा प्रत्येकं जातकस्य भिन्ना भिन्ना स्थितिः वर्तते। एकस्मिन्नेव वातावरणे, एकस्मिन्नेव समवाये निवसन्तौ द्वौ एकस्मिन्नेव प्रकल्पे एकैनैव धातुना प्रभावितौ, परन्तु रुगुणौ भिन्नौ भिन्नौ भिन्नदृशा भवतौ इति अस्माभिः बहुधा अवलोकितः। अतः जातकस्य जन्मकालम् आधारीकृत्य आदितः एव रोगस्य पूर्वानुज्ञानं, यथा बालानाम् अरिष्टज्ञानं भवति, यथा जातकस्य किमपि अस्माभिः आजीवनं सम्पूर्णं शुभाशुभत्वं निर्णीयते, सर्वेषां शुभाशुभत्वं तावत् समीचीनं संगच्छति न वा इति तु भिन्नः विषयः, परन्तु अयं जातकः
ईदृक् दोष प्रधानः एतादृशः रोगः अस्मै भवितुमर्हति। भवतु इदमित्थक्तया वक्तुं न पार्यते चेत् वातजः पित्तजः कफजो वा इत्येतत् तावत् अगर यदि वर्गीकृत्य अस्माभिः वक्तुं शक्यते चेत् तदा आधारीकृत्य प्रागेव बाल्यकालादेव तस्य तथा भूतं तावत् मॉनिटरिंग इति अस्माभिः किम् उच्यते तावत् तस्य निरीक्षणं क्रियते चेत् तदानीं प्राक् कल्पनया एव प्राक् अनुसन्धानेन एव अस्माभिः रोगाणां पूर्वानुमानं विधाय अस्मिन् क्षेत्रे कदाचित् दिल्लीस्थ विश्वविद्यालय द्वारापि चिकित्सा ज्योतिषशास्त्रयोः समवेत अध्ययनं विधीयते इदानीन्तने काले। अतः तथा भूतः स्तुत्यः प्रयासः हिंदू विश्वविद्यालयेपि अस्माकं शोधकछात्रैः प्रायशः रोगान् आधारीकृत्य अयं तावत् सुअवसरः वर्तते अत्र तीयानां कृते यत् कश्चन चिकित्सालयः कश्चन ज्योतिर्विद्यालयः उभौ अपि सहैव परिसरे स्थितौ वर्तेते। अतः अस्माकं कृते इयं व्यवस्था अस्माभिः कर्तव्या यत्र चिकित्सकाः ज्योतिर्विद् साकं सम्मिल्य ज्योतिर्विदः अपि चिकित्सकेन साकं सम्मिल्य कश्चन मार्गविशेषः तावत् कश्चन मार्गविशेषः अस्माकं कृते अनुसृतो भवेत् इति। प्रायशः रोगद्वयं वर्तते यस्य उल्लेखम् आवश्यकम्। अनपत्य विमर्शः, अनपत्यम् इत्युक्ते सन्तत्यभावः। अनपत्य विषये शोधकार्यमत्र जातमस्ति। तस्य तावत् अस्माकं सविधे या फलश्रुतिः प्राप्ता अस्माभिः तत्र अवलोक्यते। अस्मिन् विषये किं कृतम्, आदौ विवाहात् एव उभयोः वरवधोः तथ्यानि स्वीकृतानि, पुनः तेषां स्थिति प्रकृति धातु जीवादीनाम् अध्ययनं विधाय का समस्या बहुषु तावत् प्रायशः किं भवति अस्माकं कृते विभागः अस्ति तथा भूताः केचन विभागाः सन्ति। यथा इन्फर्टिलिटी विभागः एव वर्तते, कर्णरोगस्य विभागः भिन्नः, नेत्ररोगस्य विभागः भिन्नः। अतः चिकित्सालयेषु अस्माकं कृते सौविध्यमस्ति यत् यं विषयम् अधिकृत्य वयं किमपि कर्तुं प्रभवामः तस्य विषयस्य कश्चन भागविशेषः चिकित्सालयेषु उपलब्धः। अतः अस्माकं कृतेपि इतस्ततः भ्रमणम् अधिकं न स्यात्, साक्षात्तया तस्मिन् विभागे एव सम्प्राप्य तं विभागं सम्प्राप्य प्रायशः सहस्राः तत्रैव रोगिणः नेत्रस्य वर्तन्ते। तेषु सर्वेषु कीदृक् तावत् साम्यं वर्तते, तेन साम्येन कः योगः जायते, कथं भूतः एतस्मिन्नेव जातके एतेषु एव जातकेषु सर्वे तावत् नेत्ररोगिणः सर्वे तावत् अनुपत्यतां भजन्ते इति अस्माकं कृते कश्चन अवसरः वर्तते, विकल्पोऽपि अस्ति। केवलं समन्वयः अस्माभिः यदि वर्तमान समये क्रियते अस्मिन् क्षेत्रे अस्यां दिशि महान् लाभः अस्माकं कृते वर्तते। अनपत्य विषये अस्थमा प्रायशः तथा भूताः संक्रामक रोगाः सन्ति, अस्थमा वर्तते। एतस्मिन् विषयेपि महती प्रक्रिया अत्र कारिता जनैः महान् लाभश्च अस्माभिः प्राप्तः। यतोहि यथापेक्षितं भवतु नाम दशसु शतसु क्षम्यतां दशसु सहस्रेषु वा केवलं 100 एव सकारात्मकाः अस्माभिः लब्धाः, परन्तु कियदन्तरं किमर्थम् एतस्मिन् प्रकल्पे अधिकाः जाताः इति किमपि तावत् योगविशेषमपि अस्माभिः तत्र उद्घाटयितुं शक्यते। एतेन कालजन्यं यत् अन्तरं ज्योतिषशास्त्रे कालजन्यं यद् अन्तरं तस्य अन्तरस्य अपाकरणम् अस्माभिः कर्तुं शक्यते। अस्मिन् विषये चिकित्साशास्त्रे ज्योतिर्विज्ञानस्य समन्वयेन कश्चन नूतनपन्था अस्माकं कृतेपि स्यात्, समाजस्य कृतेपि कश्चन महान् लाभः। अपरः तावत् तृतीयः वर्तमान समये इतिहासज्ञाने परिज्ञाने अस्माकं कृते महान् लाभः। ज्योतिर्विज्ञानस्य ऐतिहासिकमपि किमपि महत्त्वं वर्तते। यतोहि इतिहासपरम्परायां कस्यचित् राष्ट्रविशेषस्य केनचित् राष्ट्रविशेषेण अथवा कस्यचित् राष्ट्रस्य भूगोलविशेषस्य खण्डविशेषस्य वा कदा प्रगतिः
कदा वा तस्य अवनतिः इति अस्माकं सविधे इतिहासे लिखितमस्ति। यथा पश्यन्तु भवन्तः, भारते कस्मिन् कस्मिन् समये आक्रमणं जातम् इति अस्माकं सविधे तथ्यानि वर्तन्ते। अस्मिन् कालखण्डे अयं तावत् विवादः जातः, अयं संग्रामः जातः, एषः तावत् कालखण्डः निर्धारितः। अस्माकं कृते किमपि न कर्तव्यं। भूखण्डं निर्धारितं भारते इदं वर्तते। अमेरिकायां प्रायशः सर्वेषु राष्ट्रेषु आक्रान्ताः वर्तन्ते एव। अतः तेषां सूची, कालसूची अस्माभिः निर्मीयते। तदनन्तरं तां सूचीम् आधारीकृत्य तस्मिन् समये तस्मिन् राष्ट्रे सांहितिकं तावत् कीदृशं तावत् स्वरूपं ग्रहाणाम् आसीत् इति यदि अस्माभिः समीक्षणं क्रियते, तेन किं राष्ट्रस्य ऐतिह्यं, राष्ट्रस्य भविष्यमपि अस्माभिः निरूपयितुं शक्यते। यथा भारते यस्मिन् विगत शताब्द्यां दौर्भिक्षं, सुभिक्षं, अतिवृष्टि, अनावृष्टि अथवा विशेषतया सत्ता परिवर्तनं किमपि अभवत्, तस्य कालखण्डस्य अध्ययनं सर्वेषु कालखण्डेषु तस्मिन्नेव वत्सरे, तस्मिन्नेव समये ग्रहाणां युतिः का आसीत्, स्थितिः का आसीत्, ग्रहाणां परस्पर स्थिति युति 4 वर्षात् अस्मिन्नेव वत्सरे किमर्थम् इयं घटना समुत्पादिता, पुनः इयं स्थितिः अन्येषु राष्ट्रेषु कस्मिन् समये भवति, तस्मिन् समये तस्मिन् राष्ट्रे कीदृशी स्थितिः जाता, तेषां इतिहासावलोकनं तु वर्तते एव। अतः इतिहास सापेक्षं ज्योतिषशास्त्रस्य परिपुष्टनम् उतवा ज्योतिषशास्त्रानुपेक्षम् इतिहासाध्ययनं। यतोहि यदि वयं पश्यामः, यदि ग्रहाणां किमपि कश्चन प्रभावः भूमौ पतति चेत् तर्हि नूनं कस्याः अपि घटनायाः कश्चन खगोलीयः सम्बन्धः वर्तते एव। अस्मिन्नेव वत्सरे अयं विषाणुः समागतः, कीदृशः, इदानीं प्राक् काले कदा कदा समागतः, इदानीं कियत् पर्यन्तं भविष्यति इति अस्माकं कृते प्रकृत्या डाटा, अस्माकं कृते तथ्यानि वर्तन्ते। अस्माकं कृते दायित्वं किमपि नास्ति। केवलं ज्योतिषशास्त्रस्य ये सिद्धान्ताः, ते सिद्धान्ताः समयानुगुणं तत्र सापेक्षं सम्मिल्य अस्माभिः अन्तर्विषयकाः ये शोधाः सन्ति, अस्मिन् विषये भवतु, वयं तु केवलं चर्चयिष्यामः। ये तथा भूताः सन्ति ते अस्मिन् विषये कृत संकल्पाः कार्यं कुर्वन्ति अपि, क्रियमाणाः अपि सन्ति। बहव्यः शोधपरियोजनाः क्षेत्रेऽस्मिन् प्रस्ताविताः अपि सन्ति। अतः अयं ऐतिहासिकदृष्ट्या अपि ज्योतिषशास्त्रस्य अध्ययने ज्योतिषशास्त्रस्य महान् महत्त्वं वर्तते इतिहासे। एतदनन्तरं पश्यामः, वैयक्तिके विषये बहवः स्युः, परन्तु दैनिकजीवने तु बहवः विषयाः तथा भूताः सन्ति ये अस्माकं तावत् ज्योतिषशास्त्रस्य वर्तमानशताब्द्यां कश्चन व्यक्तिविशेषः किमपि कुर्यात् उतवा संस्था किमपि कुर्यात्, कश्चन शोधार्थी शोधकार्यं कुर्यात्, परन्तु प्रतिपदं मानवजीवने ज्योतिर्विज्ञानस्य प्रासंगिकता अनुदिनं वर्तते। भवतु पुराकाले अस्माभिः ग्रहणं क्रियते स्म, इदानीमपि तथा भूताः बहवः विषयाः यत्र ज्योतिर्विज्ञानस्य प्रयोगः अस्माभिस्तु क्रियते एव। ज्ञायते न वा ज्ञायते इदमेव तावत् ज्योतिर्विज्ञानं, परन्तु यथा वास्तुशास्त्रस्य इदानीं वर्तमान समये पश्यामो वयं, संहितायां यदि किमपि शास्त्रविशेषं प्रभावम् उत्पादयति तत्तावत् वास्तुशास्त्रं भवति। मानवस्य प्रकृत्या सह कश्चन सम्बन्धः, तत्र सूर्याकर्षणं भवति, गुरुत्वाकर्षणं भवति, पंचतत्वात्मकम् इदं जगत्, पंचतत्वात्मकम् अस्माकं शरीरम्, उभयोः जगत् शरीरयोः कश्चन सम्बन्धः, तस्य सम्बन्धस्य यथा वैज्ञानिकम् अध्ययनं वास्तुशास्त्रे क्रियते, तेन वास्तुशास्त्रस्य नियमानां परिपालनेन ये लाभाः
तेषां नियमानां तिरस्कारेण ये अवरोधाः तेषां यानि दुष्फलानि यानि सुफलानि अस्माभिः अवलोकितानि तानि सर्वाणि अवलोक्यैव इदानीं जनाः आदौ एव वास्तुशास्त्रानुगुणम् अस्माकम् आवासीयं भवनं भवेत् इति नितरां तावत् यतन्ते। अतः पश्यन्तु, अनुदिनं पश्यामः, यदि भूमौ वास्तुशास्त्रे गृहे दैनिक जीवने केवलं शौचालयः, पाकालयः, देवालयः, स्वामी गृहं तावत् एते चत्वारि तावत् स्थानानि मुख्यानि वर्तन्ते। एतेषु स्थानेषु कुत्रचित् व्यतिक्रमः यदि दैनिक जीवने जायते, इदानीं व्यतिक्रमे जाते पीडितः सन् जनाः समागच्छन्ति, सन्तः पीडिताः जनाः किमपि कर्तुं न पारयन्ति। इयं तावत् अस्माकं कृते महती समस्या। वर्तमान समये का समस्या? अस्माकं प्राचीन समये वास्तुशास्त्रे या परिपाटी आसीत् तस्मिन् समये प्रायशः भूमौ 70% तावत् वनानि आसन्। अतः वनभागः अधिकः आसीत्, शुद्धं जलम् आसीत्, प्रकृत्याः तावत् सन्तुलनम् अधिकम् आसीत्। इदानीं जनसंख्यायाः वृद्धिः भवतु, प्राकृतिकम् असन्तुलनं भवतु, इयम् अस्माकं कृते महती समस्या। यत् वास्तुशास्त्राणां ये नियमाः, तेषां नियमानाम् अभिवेशनेन, तेषां नियमानां परिपालनेन प्रकृत्याः अपि संरक्षणं स्यात्। तस्य या सकारात्मिका ऊर्जा सा अस्मत्सु प्रसरेत् इति अस्माकं कृते कश्चन महान्, अस्माकं कृते महती तावत् समस्या वर्तते। किमर्थम्? उभयोः सन्तुलनं। यतोहि इदानीं तावत् कश्चन व्यक्तिविशेषः स्वकीयं सम्पूर्णं जीवनं ऋणीकृत्य एकं गृहं क्रीणाति, पुनः तं ऋणीकृत्य क्रीते गृहे इदानीं तु भूखण्डं प्रायशः शून्यपरिमितमेव दृश्यते। इदानीं क्रीते गृहे काचन समस्या समागच्छति, तर्हि तस्यां समस्यायां समस्यायाः निदाने एव तस्य जीवनं सर्वं व्यापितं भवति। अतः वास्तुशास्त्रस्य साक्षात्तया सम्बन्धः मानवजीवने साकं वर्तते। अस्माकं कृते किं दायित्वं वर्तमान समये ज्योतिर्विज्ञानदृशा? प्रायशः इदानीं तावत् भूतलादिकं गृहं न्यूनं दृश्यते। अधुना फर्स्ट फ्लोर, सेकंड फ्लोर, थर्ड फ्लोर इत्यादिकं दृश्यते। अतः अस्माकं वास्तुशास्त्रानुसारेण कथंचित् तस्य विन्यासः कथं कर्तव्यः? यत्र एकमेव भवनम् अस्ति, यत्र भूतल संपृक्तं गृहमस्ति, तत्र समस्या न भवति। परन्तु यत्र 22तमे तले भूतले उत वा आकाशे निवसन्तः जनाः कथं वास्तुशास्त्रस्य विनियोगं करिष्यन्ति इति अस्माकं ज्योतिर्विज्ञानस्य कृते एते पक्षाः समागच्छन्ति, तथा भूताः जिज्ञासवः समागच्छन्ति। यतोहि ते किमपि परिवर्तयितुं न शक्नुवन्ति। यतोहि अधस्तात् अपि कश्चन निवसति, उपरि अपि कश्चन निवसति, मध्ये कश्चन निवासकर्ता वर्तते। तत्कृते महती समस्या। वास्तुशास्त्रस्य कश्चन नियमः तत्र यदि आभ्यन्तरे नास्ति, तर्हि यदि तस्मै अधिकारोऽपि नास्ति, किमपि परिवर्तयितुं तस्मै अधिकारोऽपि नास्ति। अतः मध्यवर्तिनः जनः कथं तस्मिन् परिवर्तनं कुर्यात् न वा कुर्यात्, एतस्मिन् विषयेपि वर्तमान समये आदौ एव अस्माभिः किमपि ज्योतिषशास्त्रस्य अवगाहनं तथा भूतं कर्तव्यं, येन अस्माकं निर्माणक्षेत्रे भूतलात् भूतलम् अधिकं तलादिकं निर्माणक्षेत्रे अस्माकं कृते विचारणीयः विषयः। चिकित्सालयः भवति, एकस्मिन् पुरा किमासीत्? पुरा आसीत् यत् एकत्र चिकित्सालयः भवति, चिकित्सालयवास्तु भवति, देवालयवास्तु भवति। परन्तु इदानीं तावत् किम्, एकस्मिन्नेव काम्प्लेक्स् मध्ये, एकस्मिन्नेव परिसरे बहवः चिकित्सालयो तत्रैव वर्तते, तस्मिन्नेव देवालयोऽपि, तस्मिन्नेव विद्यालयोऽपि, तस्मिन्नेव आवासोऽपि वर्तते। अतः एकस्मिन् परिसीम्नि क्षेत्रे सार्वजनिकं वास्तु तत्र वर्तते, तत्र विनियोगः कथं कर्तव्यः इत्येतस्मिन् विषये आधुनिकाः अभियन्तारः सिविल इंजीनियरिंग क्षेत्र मध्ये ते कार्यं कुर्वन्ति। अस्माकं ज्योतिर्विदामपि अस्माकं कृते दायित्वं, यदि एतस्मिन् विषये याः जिज्ञासाः, याः समस्याः जनानां वर्तन्ते, तासां समस्यानां, तासां जिज्ञासानां यदि अस्माभिः किञ्चित् समाधानं कर्तुं शक्यते चेत् नूनम् अस्माकं ज्योतिर्विज्ञानस्य सार्थकत्वं वर्तते इत्यत्र न कश्चन सन्देहावसरः।
पंचांगस्य प्रयोगः, मुहूर्तानां प्रयोगः, संस्काराणां प्रयोगः, तिथीनां व्यवहारः इत्येतु धर्मशास्त्रीयः व्यवहारः अस्माकं यथा उक्तं प्रागेव संचालक महोदय, धर्मशास्त्रीयः यः व्यवहारः, व्रत पर्व मुहूर्तादीनां व्यवहारः इत्यादिकं तावत् सर्वं वर्तते एव, इदानीमपि वर्तते, पुरापि आसीत्, तत्तु अस्माकं कृते निरभ्रान्तं, तस्मिन् तु काचित् समस्या नास्ति, स्वीकुर्वन्ति एव। परन्तु अन्यत् इदानीं तावत् ज्योतिर्विज्ञानस्य समक्षमेव समानान्तरमेव अन्ये विषयाः अपि चलन्ति। संहितायां धातु विज्ञानं, जीव विज्ञानं बहवः सन्ति विषयाः, परन्तु समस्या अस्माकं कृते किमस्ति, प्रासंगिकता अस्माभिः यदि समुत्पादनीया, तत्र किं जीव विज्ञान दृशा ये आविष्काराः भवन्ति, उत वा धातु विज्ञान दृशा इदानीं ये आविष्काराः भवन्ति, उत वा कृषि विज्ञाने यथा महत्वपूर्णं क्षेत्रम् आसीत्, कृषि विज्ञाने ये प्रकल्पाः इदानीम् अस्माभिः प्रयुज्यन्ते, भारत सर्वकार पक्षतः अपि एका सूची निर्मीयते यत् अस्मिन् वत्सरे अस्मिन् समये वृष्टिपतनम्, अस्मिन् समये अस्मिन् क्षेत्रे इदानीम् एतावन्मितं जलपातनं भविष्यति, एतावन्मिता वृष्टिः। तदनन्तरम् एका सूची तैः निर्मीयते, तस्यां सूच्यामपि भवतु किञ्चित् स्खलनं भवितुमर्हति तत्र, परन्तु अप टू 70% पर्यन्तं तावत् तत्र मानकम् अस्माकं प्राप्यते। तथा एव अस्माकं ज्योतिर्विदामपि महत्त्वं भारते इदानीं तावत् संचारे युगे वर्तमान शताब्द्याम् उत्तरे कश्चन ज्योतिर्विद् वर्तते, दक्षिणे कश्चन ज्योतिर्विद् वर्तते, पश्चिमे कश्चन ज्योतिर्विद् वर्तते। अस्माकं संहिताशास्त्रे बृहत् संहितायाम् आचार्य वराहमिहिरेण पवन परीक्षातः आषाढ़ मासे पवन परीक्षातः वृष्टिज्ञानं संपूर्ण वत्सर पर्यन्तं वृष्टिज्ञानं कथं कर्तव्यम् इति पवन परीक्षा द्वारा सविधिः प्रतिपादितः वर्तते। अतः राष्ट्रस्य देशस्य भिन्नेषु दिक्षु तत्र अस्माभिः भिन्ना भिन्नासु तावत् दिक्षु ज्योतिर्विद् यः वर्तते तं ज्योतिर्विद् विनिवेद्य ततः पवन परीक्षाम् उत वा ग्रह गोचरम् आधारीकृत्य तत् फलम् अस्माकं कृते किञ्चित् करणीयम्। किमर्थम् इत्युक्ते अयं विषयः सार्वजनिकः। कृषि विज्ञाने कस्मिन् समये किं कर्तव्यम् इति शास्त्रेषु मुहूर्तादिकं निर्धारितं, वैशाखे वपनं श्रेष्ठं ज्येष्ठे, परन्तु यथा समयम् अस्माकं कृते कुत्र कियन्मिति वृष्टिः, कुत्र कियन्मितं दैर्घ्यं, कुत्र कस्मिन् काले तस्य आगमनं भवति वृष्टेः मेघस्य वा, इदं संसूचनम् अस्माकं सविधे आसीत्। इदमेव संसूचनं भारत सर्वकारेण अपि क्रियते। अतः यदि उभयोः संसूचनक्रमः यदि अस्माभिः सम्मिल्य कश्चन प्रयासः क्रियेत, किञ्च पुनः तां सूचीं वयम् आदौ एव संवत्सरारम्भे एव तां सूचीं प्रकाशयामः यत् अस्मिन् समये अस्मिन् वत्सरे अस्मिन् क्षेत्रे इयती वृष्टिः भविष्यति, तेन नूनं कालांतरे शनैः शनैः आधुनिक विज्ञानस्य ये पक्षाः तेऽपि पक्षाः अस्मिन्नेव ज्योतिर्विज्ञाने समवेताः इति वयम् अवलोकयितुं प्रभवामः। पुनश्च जीव विज्ञानेन साकं पशु विज्ञानं, कृषि विज्ञानं बहवः सन्ति पक्षाः। अन्यः एकः महत्वपूर्णः विषयः वर्तते, भौतिक विज्ञानेन जातकस्य यः निर्णयः अस्माभिः क्रियते। वर्तमान समये ज्योतिष शास्त्रे अयं आक्षेपः यत् प्रायशः वर्तमान समये प्रासंगिकता वर्तते इति विषयम् अधिकृत्य किमर्थं वयं ब्रूमः, यतोहि कश्चनपि जनः विज्ञानं प्रति एतन्न ब्रवीति, परन्तु ज्योतिष शास्त्र विषये काचित् महती समस्या मध्ये समागता। तस्याः समस्यायाः निराकरणम् अस्माकं कृते आवश्यकं। किमर्थं ज्योतिष शास्त्रस्य ये अध्येतारः वर्तन्ते, ये शोधकर्तारः वर्तन्ते, ये अध्यापकाः वा वर्तन्ते, ते समाजात् पृथक् भूताः वर्तन्ते। इदानीं समस्या का अस्ति, ज्योतिष शास्त्रस्य अध्येतारः अध्ययने संलग्नाः, शोधकर्तारः शोधकर्मणि वर्तन्ते,
परंतु समाजे ज्योतिषशास्त्रम् अधिकृत्य अस्माकं कापि समस्या यदि वर्तते चेत् तर्हि सा समस्या ग्रहानुरोधेन दूरीकर्तुं शक्यते इति मनसि जनानाम् अवधारणा वर्तते। अतः अस्मिन् शास्त्रे समस्यायाः समाधानं वर्तते। कश्चित् ज्योतिर्विद् यदि अस्माकं वर्तते परिचितः, स अस्माकं सर्वासां समस्यानां समाधानं कर्तुं शक्नोति। इत्थं भूता या विचारधारा जनानां मनसि वर्तते, सा विचारधारा वस्तुतः अस्याः शास्त्रपरम्परायाः बाधिका वर्तते। ये जनाः प्रायशः शिक्षणसंस्थानपर्यन्तं न प्राप्नुवन्ति, मध्ये ये किञ्चित् अवगत्य केवलं धनलोलुपतया समाजे विराजन्ते, तैः किमपि तावत् निवेदनं विधाय जनानां मनसि या श्रद्धा आदौ भवति, कालान्तरे वारमेकं तथा भूतं परिणामं सम्यक् न प्राप्यते चेत् पुनः तेषां मनसि या श्रद्धा, सा श्रद्धा उन्मूलिता भवति। ये वारमेकम् उन्मूलिता या श्रद्धा पश्चात् अस्माभिः केनापि प्रकारेण तस्य अपाकरणं कर्तुं न शक्यते इति आदौ अस्माकं कृते दायित्वं शैक्षणिक संस्थानां कृते, यत् शैक्षणिक संस्थानां पक्षतः अस्माकं कृते सार्वजनिकं परामर्श केन्द्रं, सार्वजनिकं परामर्शं तेषां कृते स्यात्। यथा सामान्यतया जनाः कंप्यूटर लिटरेट भवन्ति, संगणक दक्षता तेषां मनसि वर्तते, ते संगणके दक्षाः सन्ति, सामान्यतया अतिदक्षाः न स्युः परन्तु सामान्यतया चालने प्रभवन्ति। सामान्यतया चिकित्सकः जनः वर्तते, कश्चन रोगः समागच्छति चेत् सद्यः किमपि तावत् कश्चन किमपि तावत् औषधिं गृह्णाति। परन्तु ज्योतिषशास्त्रविषये किमस्ति, किमपि यदि श्रूयते, कापि समस्या भवति, साक्षात्तया ज्योतिर्विद् सविधे गच्छति, स ज्योतिर्विद् जानाति न वा जानाति, किमपि तत्र परिष्कारं क्रियते, पुनः तं परिष्कारं परिष्कृत्य संपाल्य यदि लाभः न भवति चेत् पुनः तस्य मनसि विक्षोभः समायाति। अतः ज्योतिर्विज्ञानस्य कृते वर्तमान समये अस्माकं प्रासंगिकता वर्तते न वा इति तु भिन्नः पक्षः। जनानां कृते ज्योतिर्विज्ञानस्यापि साक्षरता भवेत्, ज्योतिर्विज्ञानविषये जनाः असाक्षराः न भवेयुः इति अस्माकं संस्कृत समुदायस्य कृते विशेषं दायित्वम्। यतोहि यावत् पर्यन्तं भवन्तः सामान्यं न अवगच्छन्ति यत् चिकित्सा विषये कः चिकित्सकः योग्यः, कः वैद्यः योग्यः, कस्मै गन्तव्यं, कस्य सविधे गन्तव्यं, तथा तावत् पर्यन्तं भवद्भिः सम्यक् तावत् फलं प्राप्तुं न शक्यते। तथैव ज्योतिषशास्त्रविषयेपि ये सामान्याः विषयाः सन्ति, तत्र केन प्रकारेण कस्मिन् प्रकरणे कुत्र गन्तव्यम् इति ज्योतिषशास्त्रविषये साक्षरता अस्माभिः समुत्पादनीया। तदानीं नूनम् अस्य शास्त्रस्य ये वैज्ञानिकाः पक्षाः सन्ति, तेषां सर्वेषां वैज्ञानिकपक्षानाम् अवगाहनं कर्तुं ते प्रभवन्ति। साक्षात्तया वर्तमान समये ज्योतिर्विज्ञानस्य प्रासंगिकता अपि ते अवगमिष्यन्ति। इयमेव महती समस्या। नो चेत् प्रायशः सर्वे जानन्ति यत् ज्योतिर्विज्ञाने किम् अस्ति, किं तावत् कस्मिन् क्षेत्रे अस्य प्रयोगः, परन्तु प्रायशः इदमेव तेषां प्रायशः प्रश्नः भवति रत्नधारणेन किं भविष्यति, कश्चन उपाय। वस्तुतः यदि तेषां कृते ज्ञानं स्यात्, यदि तद् रत्नविशेषं तस्य ग्रहविशेषस्य धातुविशेषेण सम्पृक्तं, तेन रत्नधारणेन तस्य ग्रहस्य ये किरणाः, ते किरणाः शरीरे सम्पृक्ताः लगेयुः इति कृत्वा तस्य या फलश्रुतिः, तस्य यः प्रभावः, स प्रभावः अस्माकं शरीरे एवं प्रकारेण परिवर्त्यते इति ज्ञानं यदि तेषां कृते स्यात्, तर्हि नूनम् इयं समस्या नोत्पद्यते। परन्तु अस्माकं सविधे यथा जनाः संगणकशिक्षिताः भवन्ति, जनाः वैद्यचिकित्साः शिक्षिताः भवन्ति, तथैव जनाः साक्षराः ज्योतिर्विदः भवेयुः। केवलम् इदं ज्ञानं तेषु स्यात् यत्
कस्यां समस्यायां कुत्र गन्तव्यं, यदि इदं अस्माकं फलं न संगच्छते चेत् तर्हि दोषः कस्य, शास्त्रस्य उत वा ज्योतिर्विदः। तेन नूनं शास्त्रस्यास्य महत् उपकारं भविष्यति। यतोहि शास्त्रं तावत् शुद्धं विशुद्धं वर्तते, किमपि तावत् तत्र आकरणीयं नास्ति। केवलं तस्य परिचायकं, तस्य निवेदनं, तस्य परिपालनम् अस्माभिः सम्यक्तया न क्रियते। यदि सम्यक्तया निर्दिष्टस्य मार्गस्य अनुसरणं क्रियते तर्हि ज्योतिषशास्त्रस्य प्रासंगिकता यथा वर्तते पुराकाले, यथा अद्यतनीय समाजे वर्तते, तथैव अग्रेपि भविष्यति इत्यत्र न कश्चन सन्देहावसरः। अत एव भास्कराचार्येण उक्तं ज्योतिषशास्त्रस्य सार्वजनिकत्वं, सार्वकालिकत्वं, प्रासंगिकत्वं वर्तते। तदुक्तं तेन तस्मात् द्विजैरध्ययनीयमेतत् पुण्यं रहस्यं परमं च तत्त्वं यो ज्योतिषं वेत्ति, क्षम्यतां, तस्मात् द्विजैरध्ययनीयमेतत् पुण्यं रहस्यं परमं च तत्त्वं यो ज्योतिषं वेत्ति नरः स सम्यक् धर्मार्थ कामान् लभते यशश्च। अतः चतुर्विध पुरुषार्थस्य प्राप्त्यर्थम् एते चतुर्विध पुरुषार्थाः विगत शताब्द्यां स्युः, वर्तमान शताब्द्यां स्युः, अग्रिम शताब्द्यां स्युः, सर्वेषां कृते प्राप्तव्याः। एतेषां पुरुषार्थानाम् अवाप्तये सर्वदा ज्योतिषशास्त्रं सर्वेषां कृते लाभप्रदं स्यात् इत्येव विनिवेद्य मत्कृते अयम् अवसरः दत्तवद्भ्यः सर्वेभ्यः आयोजन समिति मंडलेभ्यः सादरं धन्यवादान् विनिवेद्य सभाध्यक्षान् च प्रणम्य विरम्यते वाग्व्यापारेण। जयतु भारतं, जयतु संस्कृतं। नमस्काराः, प्रणामाः। धन्यवादाः। यस्य नास्ति स्वयं प्रज्ञा शास्त्रं तस्य करोति किम्। नेत्राभ्यां विहीनस्य दर्पणः किं करिष्यति। धन्यवादाः श्रीमन्तः। भवन्तः वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता न केवलं वर्तमान शताब्द्याः वरम् अग्रेपि जनाः यावद् शुभफलं ज्ञातुम् इच्छन्ति, यावद् अपत्यं वा संतान प्राप्तुम् इच्छन्ति, यावद् भवन निर्माण विषये चिन्तयन्ति, तावद् अस्य ज्योतिर्विज्ञानस्य प्रासंगिकता भविष्यति। न अत्र संदेहावसरः। भवन्तः महत्वपूर्ण विषयेषु वायुर्विज्ञानस्य, आयुर्विज्ञानस्य, जीवविज्ञानस्य इतोपि सन्ति तत्त्वानि यस्य आवश्यकता भवति तस्मिन् विषये भवन्तः विस्तरेण उद्बोधितवन्तः। धन्यवादाः श्रीमन्तः विद्यावारिधयः सहायकाचार्यः ज्योतिर्विभागस्य संपूर्णानंद संस्कृत विश्वविद्यालय वाराणसी तः समागतवन्तः भवन्तः भवतां कृते वयं सर्वे धन्यवादान् व्याहरामः। इतोपि अग्रे यदि आवश्यकता भविष्यति तदा भवन्तः अवश्यमेव आगमिष्यन्ति इति प्रार्थये। इतोपि समयः अल्पः, विषयः अधिकः,
तथापि भवन्तः सूक्ष्मरूपेण उद्बोधितवन्तः। धन्यवादाः। इतोपि यदि समयः लभ्यते चेत् वराहमिहिरेण यद् स्वशास्त्रे लिखितं वर्तते तस्मिन् विषये वायुविज्ञान विषये यद् भवन्तः उक्तवन्तः अभूत् तस्मिन् विषये भवन्तः इतोपि दास्यन्ति अवसरः इति इच्छा अस्ति। इदानीम् अलं विस्तरेण अहं प्रार्थये अस्माकं मुख्यातिथयः भवन्तः आमुखपटले समागत्य अस्मान् उद्बोधयन्तु इति। विद्यावारिधयः श्रीमन्तः ब्रह्मानंद मिश्र महोदय वर्याः। हरि ओम। ध्वनि श्रूयते? आम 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 महोदय। ओम अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। न सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। परमादरणीयाः नितान्त निर्मल स्वान्तःकरणाः ज्योतिषशास्त्रविशारदाः परमपूज्याः अस्मद्गुरवः प्रोफेसर अशोक थपलियाल गुरुचरणाः भवतां पादपद्मयोः साष्टांगं प्रणिपत्य अस्यां संगोष्ठ्यां मुख्यवक्तृरूपेण समागतान् युवविदुषः डॉक्टर मधुसूदन मिश्र महाभागान् अभिवन्द्य अस्य 15 दिवसात्मक संस्कृत महोत्सव कार्यक्रमस्य संचालकान् शब्द विद्या निष्णातान् डॉक्टर मनीष महाभागान् अभिनन्द्य अंतर्जालीय मंच संचालकान् रूपेन्द्र तिवारी महाभागान् च अभिनन्द्य वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता इति विषयम् अवलम्ब्य यथामति यथाकालं स्वविचारान् प्रकटये। दृश्यते शास्त्रे सर्वेषां शास्त्राणां निज निज नय प्रसिद्ध प्रमेय प्रतिपादनात्मकः स्वभावः। तद्यथा 25 तत्व प्रतिपादन परं सांख्यशास्त्रं, 7 पदार्थ प्रतिपादन परं वैशेषिकं, आत्मस्वरूप प्रतिपादन परं वेदांत शास्त्रं, कर्मस्वरूप प्रतिपादन परंच मीमांसा शास्त्रं, सर्वाणि शास्त्राणि स्वीय प्रमेय प्रतिपादन पराण्यपि प्रमाणम् अवलम्ब्येव प्रवृत्तानि। अस्मिन्नेव क्रमे भगवतः वेदस्य चक्षुरूपं ज्योतिषशास्त्रं खगोलीय घटना रहस्य प्रतिपादन परं सपदि जीवमात्र कल्याणार्थं ग्रहाणां शुभाशुभ फलेपि प्रतिपादयति। तत्र शास्त्राणाम् अप्रामाण्यं मनवानाः वर्तमान समये ज्योतिषशास्त्रं निरर्थकम् इति कथयन्तः बहवः दृश्यन्ते। किञ्चित् दिनानात् पूर्वमेव प्रसिद्धैः कश्चित् स्वामिभिः ज्योतिषशास्त्रस्य विषये अनर्गलः अलापः कृतः। तदर्थं विद्वत्सु महान् कोलाहलः अभूत्। किन्तु तस्य कृते यथा प्रत्युत्तरं अल्पैरेव विद्वद्भिः प्रतिवचनं प्रदत्तम्। मन्ये अहं तादृशान् पुरुषविशेषान् उद्दिश्यैव अस्यां संगोष्ठ्यां निर्धारितं विषयं व्याख्यातुं विद्वद्भिः प्रवृत्तम्। मान्याः विषय घटक प्रासंगिकता शब्दस्य अर्थः प्रयोजनम् एवञ्च
वर्तमानशताब्द्यां ज्योतिषशास्त्रस्य प्रयोजनम् इति विषयस्वरूपं फलति। प्रयोजनं च द्विविधं, दृष्टप्रयोजनम् अदृष्टप्रयोजनं च। यथा भोजनरूपकर्मणः क्षुधानिवृत्तिः दृष्टप्रयोजनम्, दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत् इति श्रुतिबोधितदर्शपूर्णमासादियागस्य स्वर्गरूपम् अदृष्टप्रयोजनम्। अस्यां स्थितौ ज्योतिषशास्त्रस्य दृष्टप्रयोजनं वर्तते। अदृष्टप्रयोजनं वा इति प्रश्ने प्राप्ते उभयविधं प्रयोजनमस्ति इति वयं दैवज्ञाः ब्रूमः। वैयक्तिकं दृष्टप्रयोजनं धर्मार्थप्राप्तिः, अदृष्टं प्रयोजनं च मोक्षः। तदुक्तं परमप्रामाणिकैः भास्कराचार्यैः। तस्माद्विजैरध्ययनीयमेतत् पुण्यं रहस्यं परमं च तत्त्वं। यो ज्योतिषं वेति नरः स सम्यक् धर्मार्थकामान् लभते यशश्च। न च अस्मिन् भास्करोक्ते पद्ये मोक्षवाचक शब्दस्य प्रयोगाभावात् ज्योतिषशास्त्रस्य मोक्षप्रतिपादकत्वं नास्ति इति तु नाशङ्कनीयम्। प्रस्तुते पद्ये च शब्दस्य प्रयोगेन तस्य समुच्चयार्थकत्वात् चकारेण मोक्षरूपं प्रयोजनं समुच्चीयते। अतः ज्योतिषशास्त्रस्य मोक्षप्रतिपादकत्वं निर्विवादं प्रमाणसिद्धं च। किं बहुना परमकारुणिकः आचार्यः नानाविधदुःखेभ्यः प्राणिनः उद्दिधिर्षुः ज्योतिषशास्त्रम् उपदिश्य नानाविधदुःखनिवारणार्थम् अस्य ज्योतिषशास्त्रस्य नाना अंगानि उपायभूतानि कल्पितानि। तत्र प्रथमम् अंगं सिद्धान्तः। सिद्धांत ज्योतिषं लोककल्याणार्थं स्वकीय महद्योगदानं बिभर्ति। इह खगोलीय ग्रहपिण्डानां गतेर्गणना गणितमाध्यमेन क्रियते। इयं च गणना मानवकल्याणाय अत्यावश्यकी। यतः चंद्रार्कयो मानवानां सर्वेषां व्यवहाराणाम् उपरि प्रत्यक्षं प्रभावः दरीदृश्यते। स च प्रभावः कदाचित् सुखकारकः कदाचित् दुःखकारकश्च इति प्रत्यक्षतः द्रष्टुं शक्यते। अस्यां च स्थितौ कदा सुखकरः प्रभावः कदा च दुःखकरः प्रभावः इति गणनाम् आश्रित्येव निश्चेतुं शक्यः। निर्णये सति क्षेत्रविशेषस्थान् मनुष्यान् सावधानीं कर्तुं शक्नुमः। यद् अद्य उल्कापातो भविष्यति वः भूकम्पः। जनसामान्ये अमुं लाभं सम्प्राप्य स्वजनजीवनं वा रक्षयितुं समर्थो भवति। इदं च प्रयोजनम् आस्तिकनास्तिको भयविदमनुष्याणाम् इति तु विदितुमेव विदुषां किंच व्ययम् अंतरेणापि सिद्धांत ज्योतिषेन ग्रहणतिथि निश्चयः क्रियते। किंच अस्माकं वेदे तां तिथिम् उद्दिश्य नानाः यागाः विहिताः वर्तन्ते। तद्यथा दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत्, वसन्ते अग्निम् आदधीत् इत्यादि। दर्शपूर्णमास यागे दर्शतिथौ त्रयः यागाः, पौर्णमास्याञ्च त्रयः यागाः विहिताः। अत्र दर्शशब्देन अमावस्यायाः पौर्णमासशब्देन पौर्णमास्यायाः ग्रहणम् अभीष्टं वर्तते। अमावस्या तिथिनिर्णयः पूर्णिमा तिथिनिर्णयो वा सिद्धान्तम् अतिरिच्य अन्येन केनचित् लौकिक प्रमाणेन शास्त्रीय प्रमाणेन वा निश्चेतुम् अशक्यम् एव। इदं सिद्धान्त ज्योतिषमेव
पूर्वोक्ता तिथिद्वय निश्चित्य अस्मान् स्वर्गकामान् दर्श पौर्णमासेष्टो प्रवर्तयति। अतः स्वर्गसाधकत्वपि सिद्धांत ज्योतिषस्य निर्विवादमेव। अनेनञ्च सिद्धांत ज्योतिषेन ग्रहादिगणनायां जातायां समष्टि व्यष्टि रूपेण फल प्रदर्शनाय होराशास्त्रं संहिताशास्त्रं च प्रवर्तेते। संहिताशास्त्रेण फलं निरूप्यते। भोक्तृभेदात् फलं द्विविधं व्यष्टिरूपं समष्टिरूपं च। यत् फलं समुदायः आप्नोति तत् फलं समष्टिफलं कथ्यते। यत् फलं व्यक्तिविशेष एव प्राप्नोति तत् फलं व्यष्टिफलम् इत्याचक्षते। अनेन च शास्त्रेण व्यष्टिरूपफलं ग्रहपिण्डानां गत्यानुसारम् अस्माकं कृते बोध्यते। यथा सिद्धान्तशास्त्रेण ग्रहगणनायां कृतायां भविष्यति अस्मिन् वर्षे सुवृष्टि इति। संहिताशास्त्रेण फले बोधिते। सुवृष्टिफलं धनधान्य समृद्धि रूपं फलं समस्तः कृषकवर्गः अश्नुते, न तु कश्चन पुरुषविशेषः। एवमेव उल्कापात रूपफल निरूपणे जाते तत्फलं स्थानविशेषस्य समस्तैः प्राणिभिः प्राप्यते। एवञ्च व्यष्टिरूपे शुभाशुभफले जनसामान्यान् बोधयित्वा नितराम् उपकरोति संहिता शास्त्र इदम्। समष्टिफल प्रतिपादनाय आचार्य वराहमिहिरेण बृहत् संहिता ग्रन्थः व्यरचि। तत्र ग्रन्थे नानाविधानि फलानि प्रतिपादितानि सन्ति। यज्ञात्वा मनुष्यः स्वजीवनं सुरक्षयितुं समर्थो भवति। समष्टिरूप फल प्रतिपादकं च शास्त्रं होराशास्त्रम्। यथा सुविस्तराब्धितरणे तर्हि साधनं भवति तद्वत् विपत्तिरूपाब्धितरणे तरिरिदं होराशास्त्रम्। इदं शास्त्रं महद्विपत्तो पतितान् मानवान् दुःखेभ्यः त्रातुम् उपायान् बोधयति। मनुष्यः पूर्वजनकृत कर्मणः शुभाशुभ फले अश्नुते तत्फलं यद्यपि केनचित् अपसारयितुं न शक्यते कर्मणा नाशस्तु भोगेनैव संभवति। तदुक्तम् अवश्यमेव भोक्तव्यं कृतं कर्म शुभाशुभं नाभुक्तं क्षीयते कर्म जन्मकोटिशतैरपि। तथापि जन्मान्तरीय कर्मफलं होराशास्त्रम् अस्मान् सम्बोध्य सावदधाति। सावधानं भूत्वा वयं तत्तत् कर्मणि प्रवृत्तामहे। यथा आकाशात् पतन्तं पर्जन्यम् अवरोधुम् असमर्थाः वयं छत्राश्रयेण पर्जन्यात् त्रातुं समर्था भवाम एव। एवमेव मनुष्यः पापकर्मफलं दुःखं पुण्यकर्मफलं सुखम् अवाप्नोति। पापाधिक्यात् दुःखाधिक्यं प्राप्नुवन् सः ज्योतिषवेतारम् उपसरति तदा सः दैवज्ञ तदैवं पापकर्मफलम् इति संबोधयन् न पुनः पापकर्मम् आचरणीयम् इति बोधयति। तदा सः मानवः पापकर्मात् विरक्तः पुण्यकर्मणि प्रवृत्तः स्वजीवने सुखं परलोके च स्वर्गं प्राप्नोति। एवं रीत्या अंगविशिष्टेन ज्योतिषशास्त्रेण मानवाः उपक्रियन्ते। इयमेव वर्तमानशताब्द्यां ज्योतिषशास्त्रस्य प्रासंगिकता वर्तते। एतावदेव उक्त्वा पुनः गुरुचरणान् समुपस्थितान् विदुषश्च नमस्करोमि विस्तरात् विरमामि च। जयतु संस्कृतं जयतु भारतम्।
धन्यवादाः विद्यावारिधयः श्रीमन्तः मिश्रमहाभागाः। इदानीं भवन्तः न केवलं ज्योतिर्विज्ञानस्य एकभागस्य वरं ज्योतिर्विज्ञानस्य अनेके भागाः सन्ति, तस्मिन् विषये तस्य महत्त्वस्य विषये उद्बोधितवन्तः भवन्तः भूयो भूयः धन्यवादार्हाः सन्ति भवन्तः यत् एतादृश महत्वपूर्ण विषये समुद्बोधितवन्तः। धन्यवादाः। इदानीं वयम् अग्रे सरामः। भवन्तः जानन्ति यद् अस्यां सभायां विद्वद् वास्तुशास्त्रज्ञाः सन्ति। श्रीमन्तः थपलियाल महाभागाः श्री लाल बहादुर शास्त्री संस्कृत विश्वविद्यालय नवदेहलीतः समागतवन्तः। स्व अमूल्य समयम् अस्मान् कृते दत्तवन्तः भवन्तः। प्रार्थये भवन्तः आमुखपटले समागत्य स्व महत्वपूर्ण उद्बोधनं समुद्बोध्य अस्मान् उपकुर्वन्तु इति। श्रीमन्तः गुरुचरणाः थपलियाल महोदयाः। ओ अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। नमो गुरुभ्यो गुरुपादुभ्यः। नमः सभायै। अस्मिन् आभासिक कार्यक्रमे मुख्यातिथिरूपेण विराजमानाः केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य अगरतला नगरतः सम्प्राप्ताः तत्र ज्योतिष विभागाध्यक्ष पदम् अलङ्कुर्वाणः ज्योतिष शास्त्रे कृतभूरि परिश्रमाः विनम्र मूर्तयः मम शिष्य प्रवराः डॉक्टर ब्रह्मानंद मिश्र महाभागाः येषां मनोहारी वक्तृत्व कौशलेन चमत्कृता शवाय्यं तादृशः मुख्य वक्तृत्व रूपे समुपस्थिताः ज्योतिष शास्त्र विचक्षणाः अनुजकल्पाः संपूर्णानंद संस्कृत विश्वविद्यालयस्य ज्योतिष विभागीय आचार्याः डॉक्टर मधुसूदन मिश्र महोदयाः अस्य आभासिक कार्यक्रमस्य आयोजक संस्थायाः छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य आयोजक मंडलस्य अध्यक्षाः श्री नवीन शर्मा महाभागाः उपाध्यक्षाः सुरेश चंद्र तिवारी महाभागाः आचार्य मुकेश चौबे महोदयाः आचार्य मोहन पाठक महाशयाः मनीष महाभागाः गणेश्वर झा महाभागाः अस्य कार्यक्रमस्य संचालकः डॉक्टर रूपेंद्र राधेश्याम तिवारी महाभागाः अन्ये अधिकारिणः सहयोगिनः समुपस्थिताः जिज्ञासवः प्रियांशः छात्राश्च। महद आमोदस्य विषयं यत् 15 दिवसात्मक संस्कृत महोत्सवस्य
अंतर्गतम अद्य ज्योतिषशास्त्रमाधारीकृत्य वर्तमान शताब्द्यां ज्योतिर्विज्ञानस्य प्रासंगिकता इति विषये व्याख्यानसत्रम् आयोजितमस्ति। आयोजनसंस्थायाः प्रेरकवाक्यं शास्त्रपरम्परा वर्धताम् अभिवर्धताम् इति शास्त्रपरम्परां प्रति मनसि श्रद्धां जनयति। अपि च संस्थायाः ध्येयवाक्यमस्ति सत्यं परं धीमहि। वाक्यमिदं शास्त्रपरम्परायाः समाचरणेन सत्यतत्त्वस्य अन्वेषणाय प्रचोदयति। अस्माकं छात्राः शास्त्रपरम्पराम् अनुसृत्य शास्त्रसंरक्षणे तत्पराः भवेयुः इति समुद्देश्येन संस्कृतमहोत्सवे शास्त्राणाम् आवश्यकता महत्त्वं च विषये समायोजितः कार्यक्रमः निश्चितरूपेण प्रशंसार्हाः सन्ति। स्वोद्बोधने मुख्यवक्तृणा डॉक्टर मधुसूदन मिश्र महाभागेन सुष्ठु प्रकारेण ज्योतिषशास्त्रस्य वर्तमान समये प्रासंगिकता प्रकाशिता। तदनन्तरं कथनस्य नास्ति कश्चित् अवसरः, तथापि सभाध्यक्षत्वेन किञ्चित् उद्बोधनं करणीयमस्ति, अतः किञ्चित् उपस्थापयामि। वस्तुतः व्यावहारिक जीवनस्य कस्मिन् क्षेत्रे ज्योतिषशास्त्रस्य आवश्यकता नानुभूयते। ब्रह्माण्डस्य नैकानां तत्त्वानां सौरमण्डलस्य नक्षत्रादीनां चाध्ययनम् अस्मिन् शास्त्रे क्रियते। ज्योतिषां ग्रहनक्षत्राणां कालस्य च बोधकं शास्त्रं ज्योतिषम् एव। तत्र ज्योतिषशास्त्रस्य प्रमुखोद्देश्यम् अस्ति यत् प्राणिनाम् उपरि ग्रहादिकानां प्रभावस्य अध्ययनं विधाय तेन शुभाशुभ कथनम्। अतः आचार्य भास्करेण कथितं ज्योतिषशास्त्रफलं पुराणगणकैरादेश इत्युच्यते। वस्तुतः वेदस्य चक्षुस्थानीय वेदांगत्वेन ज्योतिषशास्त्रस्य प्रामुख्येन वेदस्य उद्देश्यमेव ज्योतिषशास्त्रस्यापि उद्देश्यम्। तत्र वेदस्य उद्देश्यं किम्? इष्टप्राप्तिरनिष्ट परिहारस्य। वेदांगत्वेन ज्योतिषशास्त्रम् अपि शुभाशुभ फल विवेचनेन संभाव्यानाम् अशुभ घटनानां परिहारार्थं तथा च शुभफल प्राप्त्यर्थं विविध उपायान् जनयति। अतः नारद मुनेः वचनम् अस्ति अस्य शास्त्रस्य संबन्धो वेदांगम इति धातृतः अभिधेयं च जगतः शुभाशुभ निरूपणम्। वस्तुतः वैदिक कालादेव ज्योतिष शास्त्रस्य महत्त्वम् अस्ति। केचन आर्य सामाजिकाः कथयन्ति यत् ज्योतिषं वेदेषु नास्ति, परन्तु यदि वयं पश्यामः तत्र ऋग्वेद संहितायाम् उक्तम् अस्ति स्तोतारं विप्रं सुदनत्ते अन्नां यायानद्युद्यावस्तन्नयां दुशाशः। अर्थात यह विप्रः अस्ति, विप्रः नाम मेधावी अथवा वर्णः। स व्यतीतं दिनं रात्रिं च विश्रुतं कृत्वा स्तोतारं दिवसानां सुदिनत्वे प्रतिष्ठापितं कृतवान्। सुदिनत्वम् अर्थात दिनस्य सुदिनत्वं कुदिनत्वम् अपि भवति। तत्र स्पष्टमेव लिखितम् अस्ति ऋग्वेदे। तत्र वायुसैन्य संहितायां लभ्यते प्रज्ञानाय नक्षत्रदर्शं यादशे गणकम्। स्पष्टमेव अस्ति यत् तस्मिन् काले ज्योतिषज्ञः आसीत् तस्य कीदृशी प्रतिष्ठा आसीत्। तैत्तिरीय ब्राह्मणे उल्लिखितम् अस्ति यां कामयेत् दुहितरं प्रिया स्यात् इति तां निष्ठ्यायां दद्यात् प्रिये भवति। स्पष्टमेव अस्ति अत्र
एवमेव तैत्तिरीय ब्राह्मणे अपि वर्णनम् अस्ति यद् अशुभ नाम नक्षत्रेषु यज्ञादिकं कार्यं न कुर्यात्, तस्मिन् कार्येण कृतेन पापकारक दिने कार्यकरणेन समानमेव फलं स्यात् इति। एवमेव तैत्तिरीय ब्राह्मणे एकस्मिन् प्रसंगे वर्णितम् अस्ति यत् मात्स्य ऋषिः शुभकाले किमपि कार्यं कृतवान् यत् साफल्यम् अभजत्। तो शुभकालस्य ज्ञानं विना ज्योतिषं न संभवति। यदि शुभकालस्य ज्ञानं तद् ज्योतिषं न कथमपि न संभवति। एवमेव तत्र दर्श पौर्णमासादि यज्ञानां विचारः अस्ति। अमावस्यायाम् अमावस्यां यजेत्, पौर्णमास्यां पौर्णमासीं यजेत् इत्यादीनां दर्श पौर्णमावस्या अमावास्यादि यज्ञानां संपादनाय तिथ्यादि काल ज्ञानम् अपेक्षितम् एव। एवमेव अथर्वणे ज्योतिषं कथितम् अस्ति चतुर्भिर्कारे कर्म सिद्धिर्हेतुर्विचक्षणा तिथि नक्षत्र करण मुहूर्ते नेति नित्यश। अतः स्पष्टम् अस्ति यत् आवेदिक कालादेव ज्योतिष शास्त्रं सुप्रतिष्ठितम् अस्ति। तत्र सिद्धांत संहिता होरा इति भागत्रये ज्योतिष शास्त्रम् अस्ति। त्रयाणामेव भेदानां महत्त्वं वर्तते। तत्र सिद्धांत ज्योतिषं, सिद्धांत ज्योतिषस्य प्रमुख कार्यम् अस्ति पंचांग निर्माणम्। किमर्थं? व्यवहारिक काल ज्ञानार्थम्। यतो हि ज्योतिषस्य प्रयोजनस्य पूर्तिः पंचांग निर्माणेनैव संभवति। भास्करेण कथितम् अस्ति ज्योतिष शास्त्र फलं पुराण गणकेरादेश इत्युच्यते नूनं लग्न बलाश्रितं पुनरयं तत् स्पष्ट खेटाश्रयम्। काल विधान शास्त्रत्वात् ज्योतिषस्य मुख्य कार्यं तु कालगणना अस्ति, यत्तु पंचांगं विना न संभवति। कालगणनया ग्रहण उदयास्तादयः अनेके विषयाः प्रत्यक्षीभूता भवन्ति। अनेन कारणेन नारदवचनम् अस्ति अप्रत्यक्षाणि शास्त्राणि विवादस्तत्र केवलं प्रत्यक्षं ज्योतिषं शास्त्रं चंद्रार्कौ यत्र साक्षिणौ। वस्तुतः सूक्तिरियं ज्योतिषं प्रति समाजस्य श्रद्धा भावनं प्रक्रियते। अद्यापि सूर्य चंद्र ग्रहणादयः पंचांगोक्त दिनादिषु एव घटन्ति। अस्मात् ज्योतिष शास्त्रस्य प्रत्यक्षता दृग्गोचरी भवत्येव। यदि सम्यक् प्रकारेण कालगणना न स्यात् तदा अस्माकं व्यावहारिक कार्यं सम्यक् रूपेण निष्पादितं न भविष्यति। श्रुति स्मृति पुराण धर्मशास्त्रोक्त व्रत पर्वोत्सवादीनां विषये भ्रमो भविष्यति। अतः कथितमस्ति विनेतदखिलं श्रोतं स्मार्त कर्म न सिद्ध्यति। द्वितीयम् अस्ति होराशास्त्रम्, यत्तु वैयक्तिकं श्वासुफलं जनक्ति। होराशास्त्रं मनुष्येन कृतं श्वासु कर्मानुसारेण तस्य जीवने समागतानां श्वाशुवत्व घटनानां प्रकाशनं करोति। यथोक्तं वराहमिहिराचार्येण यदुपचितमन्य जन्मनि श्वासुवं तस्य कर्मणः पंक्तिं व्यञ्जयति शास्त्रमेतत् तमसि द्रव्याणि दीप इव। होराशास्त्रविदं मनुष्यस्य कर्मणां फल विपाक कालं प्रस्तौति। तत्र जन्मपत्रिकादि माध्यमेन दशाफल काल क्रम द्वारा रोग संभावनादिकं यदरिष्टम् अथवा यदा संतान विद्या धनादीनां अभावत्व कारणं प्रस्फुटितं भवति तदा तस्य शान्त्यर्थं ग्रह शान्ति मणिधारणं दानं औषधि धारणं मंत्र जपादिकं उपचारैः प्रतिबंध योगान् स्थिरीकृत्य लौकिकम् उपायं जनयति। अनेन शास्त्रस्यास्य वेदांगत्वम् अस्ति। तृतीयो भागः संहिता। संहिता स्कन्धे समष्टिगतं परिवेशनं भवति। ग्रहाचार्यस्य स्थान विशेषोपरि को प्रभावः, ग्रहणस्य किं फलम्, उल्कापात धूमकेत्वादीनां दर्शनस्य किं फलम्, भूकंपादिः आपदः कदा संभवन्ति, वृष्टियोगः कदा अस्ति इति, डामर महामारी प्रभृतयः
अशुभ घटना कदा भवन्ति, कदा संभवन्ति, कदा राजविप्लवः संभवति, कदा उपद्रवाः संभवन्ति, कदा च प्रजा कष्टे भविष्यति इति अनेके विषयाः संहितास्कन्धे विवेचिताः सन्ति। एवमेव गृहादि निर्माण विषयमाधृत्य वास्तुशास्त्रं, श्वाशुभ शकुन, हस्तादि सामुद्रिक लक्षण प्रवृत्तयः अनेके सामाजिक विषयाः अत्र विवेचिताः भवन्ति। यदि ज्योतिष शास्त्रं न स्यात् तदा किं भविष्यति? यदि वयं विचारयामः तर्हि श्रोतकर्मणां यज्ञयागादीनां समुचितकाले निष्पादनं नैव भवितुं शक्नोति। यदि ज्योतिषं न स्यात् तर्हि धर्मशास्त्रोक्तानां पर्वणां रामनवमी, जन्माष्टमी, रक्षाबंधन, विजयादशमी, होलिकोत्सव आदीनां समुचितं निर्णयं न भवेत्। यदि ज्योतिषं न स्यात् तर्हि ग्रहण दिनस्य तस्य स्पर्श मोक्षादि कालस्य ज्ञानं न संभवति। ग्रहणस्य न केवलं वैज्ञानिक दृष्ट्या अपितु धार्मिक दृशा अपि अत्यन्तं महत्वम् अस्ति। आचार्य भास्करेण कथितम् अस्ति, बहुफलं जपदान हुतादिके स्मृति पुराण विदः प्रवदन्ति सदुपयोगी जने सचमत्कृति ग्रहणमिन्द्विनयो कथयाम्यतः। अतः कथयितुं शक्नुमः यत् ज्योतिष शास्त्रं विना, सम्यक् ग्रहण ज्ञानं विना धार्मिक आचरणस्यापि लोपो भविष्यति। एवमेव यदि ज्योतिष शास्त्रं न स्यात् तर्हि संक्रांति, महावारुणी, कुंभादि योगानां ज्ञानं विना तीर्थादिषु स्नानादि पुण्यस्य सौभाग्यं कथं संभवति? एवमेव पितॄणां श्राद्धतिथे ज्ञानं विना श्राद्धतिथे श्राद्धपक्षे तर्पणादि कार्यं न संभवेत्। नवरात्रि अवसरे घटस्थापनादि कार्यं ज्योतिषं विना कथं भवितुं शक्नोति? एवमेव यात्रा, वास्तु प्रारंभ, गृह प्रवेश, राज्याभिषेक, अग्न्याधान आदि मुहूर्तानां कृतेपि ज्योतिषस्य ज्ञानम् आवश्यकम् एव। एवमेव नामकरण, चूड़ाकर्म, अन्नप्राशन, यज्ञोपवीत, विवाहादि संस्काराणां, वधु प्रवेश, द्विरागमन प्रभृति मुहूर्तानां च कृते पंचांग ज्ञानम् आवश्यकम् एव। वस्तुतः न केवलं मनुष्यस्य जन्मतः मृत्युपर्यन्तम् अपि च मरणात् अनन्तरम् अपि ज्योतिषस्य आवश्यकता भवत्येव। एवमेव यदि ज्योतिषं न स्यात् तर्हि भद्रा, रिक्ता, गण्डमूल, पंचक, महापातादि दोषाणां ज्ञानं कथं संभवति? एवमेव दैनिक उपयोगी मुहूर्त, कृषि कर्म मुहूर्तादीनां कृते ज्योतिष ज्ञानम् अपेक्षितं वर्तते। प्राचीन कालतः एव वृष्टि ज्ञान हेतुः तिथि नक्षत्रादीनां प्रयोगः कृषकाः कुर्वन्ति। नक्षत्राणां स्थितिः पौष मासस्य पूर्णिमा दिने वायु परीक्षणाधारेण ग्रामीण क्षेत्रेषु वृष्टेः अनुमानं जनाः कुर्वन्ति। वस्तुतः मनुष्यस्य जीवने समस्त संस्कारः, व्रत, पर्व, उत्सव, धार्मिक आचरणः ज्योतिषं विना भवितुं नार्हन्ति। वस्तुतः मुख्यवक्तृणा, मुख्यातिथिना च यत् किञ्चित् उपस्थापितं तस्य एव पल्लवनं मया कृतं। डॉक्टर मधुसूदन मिश्र महोदयेन येन प्रकारेण ज्योतिर्विज्ञानस्य प्रासंगिकता प्रतिपादिता, पुनश्च ब्रह्मानंद मिश्र महाभागेन स्व उद्बोधनं प्रस्तुतं, तदनन्तरं कथमपि कथनस्य अवसरः नास्ति। तथापि सभाध्यक्षत्वेन किमपि वक्तव्यम् आवश्यकम् आसीत् इति धिया मया किञ्चित् कथितम्। संस्कृत महोत्सवोऽयं भारत सर्वकारेण घोषितस्य संस्कृत दिनस्य परिप्रेक्ष्ये अस्ति। तत्र मनसि प्रश्नः समुदेति यत् कस्मात्
भारतदेशे एव संस्कृतदिवसस्य हिन्दीदिवसस्य च आचरणस्य आवश्यकता वर्तते। आङ्ग्लभाषादिनं तु न श्रूयते कस्मिन्नपि देशे तस्य भाषायाः दिनं तु नाचर्यते। तर्हि कथं भारते एव संस्कृतदिनं हिन्दीदिवसो वा? अयं प्रश्नः विचारणीयः। वस्तुतः अस्माकं व्यवहारे प्रतिदिनमेव संस्कृतं भवेत्। यावत् संस्कृतभाषा तावदेव अस्माकं शास्त्राणि। यतोहि अस्माकं सर्वाणि शास्त्राणि संस्कृतभाषायामेव निबद्धानि सन्ति। अतः प्रतिदिनमेव संस्कृतमयं भवेत्। यदि प्रतिदिनमेव संस्कृतमयं भविष्यति तदा वर्षमध्ये वारमेकं संस्कृतदिनस्य आचरणस्य आवश्यकता एव न भविष्यति। अधिकः कालः सञ्जातः, कालभूतकमेव ज्योतिषं, वयं तु तस्य उपासकाः, अतः कालस्यानुपालनम् आवश्यकम्। अतः अधिकं नोक्त्वा आयोजनसमितिं समुपस्थितान् विदुषश्च एकतन्त्रेण धन्यवादं समर्प्य विरमामि। धन्यवादाः। धन्यवादाः गुरुचरणाः। भवन्तः संपूर्ण यद् ज्ञानं वर्तते, यानि आवश्यकानि सन्ति, तस्मिन् विषये भवन्तः विस्तरेण समुद्बोधितवन्तः। भवतां चरणकमलेषु भूयो भूयः नमामः। इदानीं समयस्तु नास्ति, अतः अलं विस्तरेण अहं धन्यवाद ज्ञापनाय अस्माकं ये सचिवाः सन्ति तान् निवेदये भवन्तः समागत्य एतेषां विदुषां कृते कार्तज्ञं ज्ञापयन्तु इति। धन्यवादाः आचार्याः। कालाः अतीताः, कालः इदानीं गच्छति एव। तर्हि अस्याः सभायाः सभाध्यक्षाः लाल बहादुर राष्ट्रीय संस्कृत विश्वविद्यालयस्य ज्योतिषविभागस्य विभागाध्यक्षाः आचार्याः शिष्यवत्सलाः परम पूज्याः गुरुचरणाः। मम प्रार्थनामेव स्वीकृत्य एते आचार्याः भवन्तः समागताः। एतदर्थं संस्थानपक्षतः राज्यपक्षतश्च भवतां चरणकमलेषु प्रणमाञ्जलिं विनिवेद्य इदानीं धन्यवादः अस्माभिः ज्ञाप्यन्ते। यदा वयम् एतादृशमेव भवन्तं स्मरामः चेत् भवताम् आशीर्वादः एवमेव अस्मत्सुपरि स्यात् इति कामये। तथैव अत्र अस्याः सभायाः मुख्यातिथयः सन्ति अस्माकं पूज्याः आचार्याः, ज्योतिषशास्त्रे कृतभूरि परिश्रमाः, केन्द्रीय संस्कृत विश्वविद्यालयस्य ज्योतिष विभागस्य एते विभागाध्यक्षाः सन्ति। त्रिपुरा अगरतलातः एते आचार्याः इदानीं वर्तमानाः सन्ति। एतेषामपि चरणकमलेषु नतिततिः विनिवेद्य तत्र धन्यवादाः वितीर्यन्ते। अथ च अस्य सभायाः ये प्रवक्तारः आसन्, अस्माकम् अग्रजाः विद्यावारिधयः पूज्याः परम विद्वांसः, इदानीं काश्याम् एतेषाम् उपस्थितिः वर्तते। संपूर्णानंद संस्कृत विश्वविद्यालयस्य ज्योतिष विभागस्य एते सहायक प्राध्यापकाः सन्ति। एतेषामपि चरणकमलेषु अहं प्रणमाञ्जलिं विनिवेद्य मम प्रार्थनां स्वीकृत्य एते आचार्याः आगताः। एतदर्थम् अहं
तत्र धन्यवादमेव वितनोमि। आचार्याः मिश्रमहाभागाः डॉक्टर मधुसूदन मिश्रमहाभागाः आचार्याः। अथ च अत्र ये विराजन्ते अस्माकं संस्थानस्य सभाध्यक्षाः, संस्थानस्य आचार्याः अध्यक्षाः व्याकरणाचार्याः नवीन शर्मा महाभागाः, एतेषामपि अत्र धन्यवादं व्याहरामि। अथ च कुसुम महाभागाः, अथ च महावीर शर्मा महाभागाः, पीयूष जायसवाल महाभागाः, अथ च अत्र आचार्य मुकेश चौबे महाभागाः अत्र अस्माकं संस्थानस्य संगठन सचिवाः सन्ति। अस्माकं संस्थानस्य वरिष्ठ सदस्याः अत्र मोहन पाठक महाभागाः अत्र विराजन्ते। एतेषां सर्वेषाम् एकतन्त्रेण धन्यवादां वितीर्य अत्रैव विरमामि, यतो हि कालः इदानीं याति। एतदर्थं पुनः सञ्चालनाय रूपेन्द्राचार्याय च धन्यवादाः। धन्यवादाः, धन्यवादकृद्वद्भ्यः अपि धन्यवादाः। इदानीं वयं सर्वे शान्तिपाठं कुर्मः, अनन्तरं कल्याणमन्त्रं, तदनन्तरं महोदयः या सूचना वर्तते, आमां सूचना, आमां भवतु। एका सूचना, क्षम्यतां, सूचना अस्ति एका। शनिवासरे अर्थात स्वः संस्कृत गीत प्रतियोगिता, आम संस्कृत गीत प्रतियोगिता स्वः भविष्यति। अतः ये प्रतिभागिनः इच्छन्ति ते सर्वे अत्र आयुः इत्यस्य नास्ति बाधा, सर्वेपि अस्यां प्रतियोगितायां भागग्रहणं कर्तुं शक्यन्ते। अतः श्वः शनिवासरे 4 प्रतियोगिता भविष्यति। अतः वयं सर्वे शान्ति पाठं कुर्मः, तदनन्तरं विरमामः। सर्वे वदन्तु। ओम द्यौः शान्तिरन्तरिक्षं शान्तिः पृथिवी शान्तिरापः शान्तिरधयः शान्तिर्वनस्पतयः शान्तिर्विश्वे देवाः शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेव। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। सर्वेषां कृते प्रणमाञ्जलि व्याहरामि। नमो नमः।